नदी सह अबकरः वहति। वाक्यं वास्तविकरूपेण अशुद्धम् अस्ति एव। नदी सह अबकरः वहति, एतत् वाक्यम् अशुद्धं भवति। शुद्धम् अत्र किं भवति? नदीना सह, नद्या सह, नद्या सह, नद्या सह। तो अत्र पश्यामः चेत् सहयोगे वयं सर्वे जानीमः तृतीया भवति, अतः नदी इत्यस्य तृतीयविभक्ति नद्या सह इति। तथैव एतत् स्मरणे स्थापनीयं, सहयोगे तृतीया इति भवति। कदाचित् नदी इति स्थाने अपि नद्या इति अपि दास्यति, तत्र नद्या इत्यस्य अपि किं कारकम् अस्ति इति कदाचित् प्रश्नः भवितुम् अर्हति एव। अतः एतत् स्मरणे स्थापयन्तु, नदी इत्यस्य तृतीया एकवचने भवति नद्या सह अबकरः वहति इति। अस्तु, अत्र शुद्धम् उत्तरं भवति तृतीयविकल्पः नद्यः इति। क्षम्यतां, विसर्ग न आगच्छति, एतदपि ध्यानं दातव्यमेव। परवर्ति प्रश्नं प्रति गच्छामः। प्रथम पंचदश ये प्रश्नाः सन्ति, ते प्रश्नाः किं भवन्ति? प्रायतः शुद्धि अशुद्धि सम्बन्धीयाः भवन्ति। बहूनामपि तस्मिन् स्थाने एव अशुद्धतां भवति, यतोहि अस्माकं तथा लेखन अभ्यासः नास्ति। लेखन अभ्यास कारणात् किं भवति? शुद्धि अशुद्धि क्षेत्रे नाम बहु अशुद्धतां भवति। अतः प्रथम पंचदश ये प्रश्नाः सन्ति, ते प्रश्नाः मुख्यतः शुद्धि अशुद्धि सम्पर्के एव सन्ति। तथापि सरलाः इति अपि वक्तुं न पारयन्ति। शुद्धं पदम् अस्ति निर्दयः, शानन्दितः, सशङ्कितः, पतिव्रता। अत्र भवन्तः सम्यक् उत्तरं किम् अस्ति वक्तुम् अर्हन्ति एव। पश्यामः चेत् अत्र शुद्धम् उत्तरं भवति निर्दयः इति। तो ये केऽपि गत मॉक टेस्ट मध्ये भागं न गृहीतवन्तः, ते अत्रापि स्वकीयमूल्याङ्कनं कर्तुम् अर्हन्ति। स्वयमपि अत्रापि कमेण्ट् बाक्स् मध्ये सम्यक् विकल्पं लेखितुम् अर्हन्ति। कियत् अङ्कान् प्राप्नुवन्ति तदपि भवन्तः अत्र वक्तुम् अर्हन्ति। शुद्धं पदम् अस्ति। अत्र किं भवति? निर्दयः। अन्येषां विषये सामान्यरूपेण चर्चां कुर्मः, यथा सानन्दितः इति अस्ति। अत्र निर्दयमध्ये पश्यन्तु, अत्र उपसर्ग निः इति उपसर्गः अस्ति। सानन्दितमध्ये पश्यन्तु, अत्र मूलशब्दः भवति आनन्दः इति। आनन्दतः सानन्दः इति भवति, किन्तु आनन्दिततः सानन्दितः इति न भवति, अतः अशुद्धं भवति सानन्दितः। तथैव अन्य एकः अपरः विकल्पः अस्ति सशङ्कितः इति। अत्रापि एतद् विकल्पः अशुद्धं भवति। पतिव्रता वास्तविकरूपेण अत्र हर्षैकारः भवेत् एव, किन्तु अत्र दीर्घैकारकारणात् एतदपि अशुद्धं भवति एव। अतः सम्यक् विकल्पः अत्र किम् अस्ति भवतां? न निर्दयः इत्येव शुद्धम् उत्तरं भवति एव। परवर्ति प्रश्नं प्रति गच्छामः। राम इति जनैः श्रुतं, राम इति नाम जनैः श्रुतं इति नामस्थाने कस्य शब्दस्य प्रयोगः भवति? नामस्य नाम्नः नाम नामानि। तो अत्र शुद्धम् उत्तरं किं भवति? रामः नाम जनैः श्रुतम् इति। अत्र शुद्धं किम् अस्ति? राम इति नाम जनैः श्रुतम्। एतत् पश्यन्तु, नाम इति शब्दः अस्ति, तद् भवति मूलतः अस्य मूलशब्दं किम् अस्ति? नामन् इति भवति। एतत् स्मरणे अपि स्थापयन्तु, यद् नाम इति शब्दः आगच्छति तस्य मूलशब्दः किम् अस्ति? मूलशब्दः भवति नामन् इति। इत्युक्ते यथा बालकः इति शब्दस्य मूलं भवति बालक इति, तथैव एतस्य भवति नामन् इति। एतस्य रूपं कथं चलति एतदपि किञ्चित् स्मरणे स्थापयन्तु। नाम, नाम्नि, पुनश्च नामानि, पुनश्च नाम, नाम्नि, नामानि, एवं प्रकारेण भवति। हलन्त अर्थात् व्यञ्जनान्त शब्दः भवति, पुनश्च क्लिबलिङ्गान्त नकारान्त भवति। एतदपि स्मरणे स्थापनीयं। कदाचित् प्रश्नः अपि आगच्छति एव, नाम इति शब्दः अथवा नामन् इति शब्दः कस्मिन् लिङ्गे भवति, अथवा अच व्यञ्जनवर्णान्त अस्ति अथवा स्वरवर्णान्त अस्ति। अतः एतदपि स्मरणे स्थापनीयं। नामन् इति शब्दः आगच्छति भवतां व्यञ्जनवर्णे, इत्युक्ते हलन्त मध्ये, पुनश्च क्लिबलिङ्गान्त अपि भवति एव। अस्तु, अग्रे गच्छामः परवर्ती प्रश्नं प्रति। शुद्धं वाक्यं नास्ति। अत्र पश्यन्तु, शुद्धं वाक्यं नास्ति। उज्ज्वलः, प्रज्वलः, सन्न्यासी, परीक्षा। वास्तविकरूपेण अत्र प्रश्नद्वयमेव अशुद्धम् अस्ति। इत्युक्ते शुद्धं वाक्यं नास्ति इत्युक्ते अशुद्धम् अस्ति। एतत् अवगच्छन्तु। शुद्धं वाक्यं नास्ति इति शब्दस्य अर्थं भवति अशुद्धम् अस्ति इति। अशुद्धं किं किम् अस्ति? उज्ज्वलः, एतत् शुद्धं भवति। उत् प्लस् ज्वलः उज्ज्वलः इति भवति। उत् प्लस् ज्वलः उज्ज्वलः इति भवति। यथा उत् त इत्यस्य, एतत् पश्यतु, उत् प्लस् ज्वलः। कदाचित् स्क्रीन् मध्ये सम्यक्तया न आगच्छति एव। उत् इत्यस्य त इत्यस्य ज मध्ये परिवर्तनं भवति, अतः तत्र सम्यक् उत्तरं किम् आगच्छति? उज्ज्वलः इत्येव भवति। तथैव प्रथमविकल्पः शुद्धम् अस्ति एव। अन्तिमं पश्यन्तु, परीक्षा इति अस्ति। परीक्षा इति अस्ति, एतदपि शुद्धं भवति। परि प्लस् इख्या परीक्षा इति भवति। किन्तु सन्न्यासी एतद् अशुद्धम् अस्ति। बहु जनाः चिन्तयन्ति सन्न्यासी शुद्धम् अस्ति इति, किन्तु वास्तविकरूपेण सन्न्यासी अशुद्धम् अस्ति। सन्न्यासी शुद्धरूपं किम् अस्ति? भवन्तः संयुक्त न्यासी
अत्र शब्दद्वयं भवति संयुक्त न्यासी। अत्र ये म अस्ति मकारस्य किं भवति अत्र एवं प्रकारेण संयुक्त न्यासी इति अस्ति। अत्र किं भवति क्षणमेकं एवं भवति सन्यासी इति लेखितुं शक्नुमः वयम्, अथवा सन्यासी इत्यपि लेखितुं शक्नुमः। अतः शुद्धम् उत्तरम् अत्र किं भवति, एतदपि किम् अस्ति, सन्यासी अपि शुद्धम् अस्ति। अत्र बहवः चिन्तयन्ति सन्यासी किं शुद्धम् अस्ति इति, एवं लिखन्ति, किन्तु वास्तविकरूपेण सन्यासी एवं शुद्धं भवति। स इत्यस्य उपरि अनुस्वारः भवेत् अथवा न इत्यस्य द्वित्वं भवेत्। एतदर्थं भवन्तः द्वित्वम् इति एकं विषयं भवति संस्कृतभारत्याः शुद्धिकौमुदी इति एकं पुस्तकम् अस्ति। तस्मिन् पुस्तके तत् सर्वमेव उल्लिखितम् अस्ति। अतः सन्यासी एकम् अशुद्धम् अस्ति। द्वितीयं भवति प्रज्वलः इति। प्रज्वलः अत्र किम् अस्ति, प्र प्लस् ज्वलः प्रज्वलः इति भवति। ज्वल अर्थात् ज्वलति यः, प्रज्वलति अत्र किं भवति, प्र इति ज इत्यस्य द्वित्वं न आवश्यकम्, एकवारमेव प्रयोगो भवेत् एव। अतः अत्र सम्यक् उत्तरं भवति विकल्पद्वयम्, ऑप्शन बी ऑप्शन सी एव। एतत् भवन्तः अवश्यम् एकवारं शुद्धिकौमुदी इति पुस्तकं कृत्वा पठन्तु, अत्यन्तं महत्त्वपूर्णं भवति शुद्धता निवारणार्थम्। अत्र भवन्तः ज्ञातवन्तः एव, क्षम्यताम्, अत्रापि पश्यन्तु उज्ज्वलः इति स्थाने उज्ज्वल कथं भवेत्, उज्ज्वल एवं प्रकारेण ज इत्यस्य द्वित्वः पुनश्च ब इत्यनेन सह अपि ब मध्ये हलन्तः भवेत्, किन्तु अत्र हलन्तः नास्ति। इत्युक्ते अत्र त्रयः विकल्पाः एव अशुद्धं भवन्ति। एतत् भवन्तः अवगच्छन्तु। अत्र अशुद्धम् इत्युक्ते उज्ज्वलः अपि अशुद्धम् अस्ति, ज अनन्तरं बकारस्य योजनं भवेत् तत्र। अतः अत्र शुद्धं वाक्यं नास्ति इत्युक्ते एते त्रयः अशुद्धाः भवन्ति, परीक्षा इति एव केवलं शुद्धं भवति। अस्तु, एतत् ज्ञातवन्तः इति चिन्तयामि। सन्यासी मध्ये नकारस्य द्वित्वं भवति, जकारस्य अत्र अधिकम् अभवत्, अत्र ज अनन्तरं हलन्तः भवेत्, येन ज इति वर्णेन सह बकारस्य अपि योजनं भवेत् एव। अत्र शुद्धम् उत्तरं केवलं पश्यामः चेत् एते त्रयः अशुद्धाः सन्ति, परीक्षा इति केवलम् एकं शुद्धम् अस्ति। परवर्ती प्रश्नं प्रति गच्छामः। बालकः डेस् उचितपदं, बालकः डेस् भीतः, क्षम्यतां, बालकः डेस् भीतः उचितपदं भविष्यति। सिंहात् सिंहेन, सिंहस्य सिंहे। अत्र सम्यक् विकल्पं यदि वयं पश्यामः, अत्र सम्यक् विकल्पः भवति अस्माकं सिंहात्, बालकः सिंहात् भीतः। अत्र यदि भवन्तः कारकप्रकरणं भवन्तः अवगच्छन्ति तर्हि भवन्तः तत्र वक्तुम् अर्हन्ति। अत्र कारकमध्ये सूत्रं किम् अस्ति, पञ्चम विभक्ति मध्ये आगच्छति भीत्रार्थानां भयहेतुः। अत्र सूत्रसंख्या भवति पाणिनीयसूत्रानुसारं 1 4 25 एवं प्रकारेण तत्र क्रमः भवति। 1 4 25 पाणिनीयसूत्रं भवति। तत्र सूत्रे वदति भीतार्थानां भयहेतुः, अर्थात् भयार्थक त्राणार्थक धातूनां योगे सर्वदा पञ्चम विभक्ति भवति इति। अस्तु, अग्रे परवर्ती प्रश्नं प्रति गच्छामः। अत्र शुद्धम् उत्तरम् आसीत् सिंहात् इति। परवर्ती प्रश्नं पश्यन्तु। शुद्धं वाक्यम् अस्ति, एतेषु शुद्धं वाक्यं किम् अस्ति? मया कर्म कर्तव्यं, मया कर्मं कर्तव्यं, कर्तव्यम् अत्र हलन्तः नास्ति, एतत् किञ्चित् द्रष्टव्यं भवति एव। कर्मं कर्तव्यं, मया कर्मणि कर्तव्यम्, अथवा मया कर्म कर्तव्यम्। पश्यामः चेत् तत्र शुद्धम् उत्तरम् अस्माकं किं भवति, प्रथमविकल्पः एव। वास्तविकरूपेण एतत् वाक्यं किम् अस्ति, कर्मवाच्ये एव अस्ति। तव्य प्रत्यये उक्तम् अस्ति, पुनश्च कर्मवाच्ये भवति एव। एतस्य यदि कदाचित् प्रश्नमपि आगच्छति कर्तृवाच्ये परिवर्तयतु, तर्हि कर्तृवाच्ये किं भवति, तद्भवन्तः कमेण्ट् बाक्स् मध्ये लिखन्तु किं भवति तत्र कर्तृवाच्ये। वास्तविकरूपेण अस्माकं वाच्य परिवर्तन इति सिलेबस् मध्ये न भवति, किन्तु शुद्धि अशुद्धि अनुगुणम् एतद् कदाचित् प्रश्नः भवितुम् अर्हति एव। शुद्धं वाक्यम् अस्ति मया कर्म कर्तव्यम् इति। द्वितीयं कर्मम् इति कारणात् एतद् अशुद्धं भवति, पुनश्च म इत्यत्र अपि हलन्तः अपि नास्ति। मया कर्मणि कर्तव्यम् इत्यपि अशुद्धं भवति, अतः एतद् अशुद्धं भवति। अन्तिमे पश्यन्तु मया कर्म, एतावत्तु सम्यक् अस्ति एव, किन्तु अन्तिमे पश्यन्तु कर्तव्यम् इत्यत्र म हलन्तः नास्ति, अतः प्रथम विकल्पमेव शुद्धम् अत्र भवति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। वेदाः सन्ति, वेदाः सन्ति, वेदाः डेस् सन्ति, इत्थ्वा अर्ध्वा रुधक् शामि। अत्र पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, वेदाः ऋध्वक् सन्ति इति। सप्तम प्रश्नस्य नाम अत्र सम्यक् विकल्पः भवति वेदाः ऋधक् सन्ति इति, इत्युक्ते तृतीय विकल्पमेव शुद्धं भवति। परवर्ती प्रश्नं प्रति गच्छामः। वास्तविकरूपेण एतस्य सम्यक् उत्तरं किं, नाम एतावत् पर्यन्तं सिद्धं न भवति। बहूनाम् अत्र भिन्नं भिन्नं मतम् अस्ति।
नाम ये चैलेंज निमित्तं मां प्रेषितवान् तत्र बहवः प्रत्येकमेकमेकं विकल्पमपि शुद्धमिति दर्शयित्वा प्रेषितवन्तः। अतः एतस्य उत्तरं किं सम्यक् भवति भवन्तः स्वयमपि वक्तुम् अर्हन्ति। पुनश्च एतत् अपि नाम सर्वेषां कृते एकम् अङ्कमपि ग्रेस् रूपेण अपि प्राप्तवन्तः। पश्यन्तु एतेषु शुद्धं नास्ति इत्युक्ते अशुद्धम् अस्ति। शिवस्वन्द्यः रामः हसति पुत्रः वदति रमां वहति। वास्तविकरूपेण अत्र हसति इति दीर्घैकार कारणात् अष्टम प्रश्ने पश्यन्तु हसति इति दीर्घैकार अस्ति, रामः हसति दीर्घैकार इति कारणात् अत्र किं भवति, एकः विकल्पः अशुद्धं भवति। रमां वहति इति अपि अत्रापि एतदपि अशुद्धं भवति। अतः भवन्तः वक्तुम् अर्हन्ति अत्र बि डि एते नाम विकल्पद्वयम् अत्र सम्यक् विकल्पः भवितुम् अर्हन्ति इति। तथापि एकवारं वदामि, एतस्य यदि सम्यक् उत्तरं किं भवति, भवन्तः यदि उत्तरं प्राप्नुवन्ति तर्हि भवन्तः तद् प्रेषयन्तु। यतोहि बहवः एकमेकं विकल्पं सम्यक् अस्ति इति दर्शयित्वा प्रूफ् रूपेण प्रेषितवन्तः, अतः तेनापि न ज्ञायते सम्यक् किम् अस्ति इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। त्वं किं पठसि कर्मणि परिवर्तयत। अस्माकं वाच्य त्रिविधं भवति, एकं कर्तृवाच्यं, कर्मवाच्यं, भाववाच्यम् इति। अत्र कर्मवाची स पृच्छति त्वं किं पठसि इति प्रश्न कस्मिन् वाच्ये अस्ति इत्युक्ते कर्तृवाच्ये अस्ति। एतस्य प्रश्नं करोति त्वं किं पठसि कर्मणि परिवर्तयत, कर्मवाच्ये परिवर्तनं करोतु। अत्र पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति भवतां, त्वया किं पठ्यते। न जाने किमर्थं बहवः त्वया किं पठ्यसे इति कृतवन्तः, साक्षात् परिवर्तनं कुर्वन्ति एव। त्वम् इत्यत्र किं भवति, कर्तृवाच्ये त्वम् अस्ति चेत् तस्य तृतीयविभक्ति एकवचनं कुर्वन्तः त्वया इति भवति। किम् इति प्रथमविभक्ति मध्ये अस्ति अथवा द्वितीयविभक्ति मध्ये अस्ति चेत् तस्य प्रथमविभक्ति भवति। तत्र किम् इत्यस्य किमेव भवति। अनन्तरं पठसि इति क्रियापदस्य अपि किं कुर्वन्ति, तत्र मध्यमपुरुषः अस्ति, अतः अत्रापि मध्यमपुरुषं कुर्वन्ति। किन्तु वास्तविकरूपेण कर्मणि यदा प्रयोगः भवति तस्मिन् समये किं भवति, किम् अनुसारं प्रथमविभक्ति अनुसारम् एव क्रियापदस्य प्रयोगः भवति। अतः किं पठ्यते, अत्र किं भवति, किं पठ्यते इति भवति। बहवः किन्तु त्वया किं पठ्यसे इति स्थापितवन्तः विकल्प बि इति। केचन तु नाम किं चैलेंज अपि कृतवन्तः एतत् सम्यक् अस्ति इति, किन्तु वास्तविकरूपेण सम्यक् उत्तरं भवति त्वं किं पठ्यते इति शुद्धं भवति एव। त्वं पठ्यते अपि अशुद्धं भवति, त्वया पठ्यसे अपि अशुद्धं भवति। अतः स्मरणे स्थापयन्तु। युष्मत् शब्दः अस्ति इति कारणात् कर्मवाच्ये अपि समानप्रयोगः न भवति। कर्मवाच्ये कर्तृपदानुसारं प्रयोगः भवति, त्वया किं पठ्यते इति शुद्धं भवति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। दशमः प्रश्नः अस्ति, शुद्धपदानां समूहः नास्ति। शुद्धपदानां समूहः नास्ति। नेतृगणः जगज्जननी, महान् पैतृकः, पुनश्च प्रवृत्ति एकान्तिकः, एकत्रः ततः। एकमेकं विकल्पं पश्यन्तु। अत्र किम् अस्ति, एकत्रः ततः। एकत्र इति किम् अस्ति, अत्र अस्माकम् एक अव्ययपदं भवति, ततः अपि किं भवति, एकं किं भवति, अव्ययपदमेव भवति। अतः सम्यक् समूहः अस्ति पदानां। नेतृगणः जगज्जननी अपि एतयोः अपि किम् अस्ति, सम्यक् गणः भवति। महान् अस्ति, पैतृकः अस्ति, पुल्लिङ्गान्त अस्ति, एतदपि सम्यक् विकल्पः भवति। किन्तु सम्यक् गणः नास्ति चेत् कयोः नास्ति इत्युक्ते प्रवृत्तिः पुनश्च एकान्तिकः। प्रवृत्तिः भवति इकारान्त इति, इकारान्तपदे आगच्छति प्रवृत्तिः इति, एकान्तिक पुल्लिङ्गे अस्ति। अतः एतयोः मेलनं सम्यक् नास्ति इति कारणात् अत्र शुद्धम् उत्तरं किं भवति, ऑप्शन सी एव अत्र अस्माकं शुद्धम् उत्तरं भवति। परवर्ती प्रश्नं प्रति गच्छामः। 11 प्रश्नः अस्ति, किमस्ति पश्यन्तु। वारणार्थे विभक्ति स्यात्। वारणार्थे का विभक्ति भवति, सप्तमी, द्वितीया, पंचमी अथवा पंचमी षष्ठी। अत्र पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, वारणार्थे अस्माकं भवति पंचमी विभक्ति। अत्र सम्यक् पंचमी विभक्ति इति भवति। केचन अत्र किं पंचमी षष्ठी इति शुद्ध उत्तरम् इति उक्त्वा आन्सर् चैलेंज कृतवन्तः एव, किन्तु वास्तविकरूपेण पंचमी मध्ये एव सर्वे अङ्कान् प्राप्तवन्तः। अहमपि स्वयमपि तत्र व्याकरणदर्पणे अपि दृष्टवान्, षष्ठी विभक्ति मध्ये कुत्रापि उल्लिखितं नास्ति वारणार्थे इति। पंचमी विभक्ति एव भवति, पंचमी विभक्ति मध्ये एव वारणार्थ नाम ईप्सितः, अर्थात् अभिलिखित वस्तु व्यक्ति पदार्थ यस्मात् वारणं भवति तत्र एव पंचमी विभक्ति भवति। यथा धानेभ्यो गां वारयति, अथवा चलचित्र दर्शनात् पुत्रं वारयति पिता,
एतेषु स्थानेषु पञ्चमी विभक्ति भवति, किन्तु पञ्चमी षष्ठी इति ये उक्तवन्तः एतत् तु अशुद्धं भवति। षष्ठी विभक्ति इति यदि कुत्रचित् उल्लिखित अस्ति नाम तद् अपि किं भवेत्, तत् प्रमाणयुक्तं पुस्तकं भवेत्। वास्तविकरूपेण एकं वाक्यं भवति श्रुतयोः विभिन्ना इति, भिन्नभिन्नपुस्तकेषु भिन्नं भिन्नं मतं भवति, भिन्नभिन्नलेखकानां भिन्नं भिन्नं चिन्तनं भवति, किन्तु ग्रहणयुक्तं पुस्तकं भवेत्। अतः व्याकरणदर्पणस्य यथा मया उदाहरणं दत्तं तथैव यदि पुस्तकं कुत्रचित् अस्ति सर्वकारपक्षतः यदि प्रकाशितं भवति तत्र ये षष्ठीविभक्ति अस्ति तर्हि प्रेषयन्तु, अन्यथा पञ्चम विभक्ति वारणार्थयोगे पञ्चम विभक्ति इति शुद्धं भवति एव। परवर्ती प्रश्नः अस्ति विश्वास श्रद्धा अर्थे विभक्ति भवति। विश्वास श्रद्धा अर्थे एतेषु स्थानेषु का विभक्ति भवति? षष्ठी सप्तमी पंचमी चतुर्थी। अत्र सम्यक् विकल्पः किमस्ति? सप्तमी विभक्ति एव भवति। विश्वास श्रद्धा इत्यादि क्षेत्रेषु अस्माकं किं भवति? सप्तमी विभक्ति एव भवति। तदर्थमपि एकं शुद्धं नाम किं भवति, क्षम्यतां शुद्धं नास्ति, एकं सूत्रं भवति, तद् इदानीं वदामि। सम्यक् भवति सप्तमी इति, अत्र सूत्रम् अपि न स्मरामि। सप्तमी विभक्ति मध्ये विश्वास श्रद्धा निपुणः कुशलः एतादृशाः शब्दाः अपि यथा इतोपि सन्ति एव, दक्षः पटु इत्यादि शब्दानां प्रयोगः एव भवति एव। तथैव निधातुयोगे अपि भवति, अभिलाष क्षेत्रे अपि एतेषु स्थानेषु किं भवति? सप्तमी विभक्ति एव भवति। परवर्ती प्रश्नं प्रति गच्छामः। अशुद्धम् अस्ति, अशुद्धम् इति वदति। धर्मात् रूते अशुद्धम् इत्युक्ते त्रयः शुद्धाः सन्ति, एकम् अशुद्धं भवति एव। एकमेव अशुद्धम् अत्र, धर्मात् रूते न सुखम्। पुनश्च क्रोशं कुटिला सरीत्। परवर्ती समये वदति पापीने न धनं दद्यात्। अत्र अशुद्धं किम् अस्ति भवन्तः वक्तुम् अर्हन्ति एव। कश्चन साक्षात् दूरवाणीं कृत्वा अपि उक्तवान् एव यत् अभिक्रुध्यति इति, अत्र किम् अस्ति? शुद्धम् अस्ति इति। भवान् अशुद्धम् इति किमर्थं स्थापितवान्? अत्र सम्यक् उत्तरं भवति तृतीय विकल्प एव, कर्णः कृष्णाय अभिक्रुध्यति इति। एकः दूरवाणीं कृत्वा साक्षात् उक्तवान् एव, न अभिक्रुध्यति अपि अशुद्धम् अस्ति इति, किन्तु अत्र द्रष्टव्यमस्ति क्रुध्यति मध्ये दीर्घैकारः अस्ति एव। यदा कदापि वयं चयनं कुर्मः तदा सम्यक् रूपेण किं विकल्पान् अपि द्रष्टव्यं भवति। रूते योगे भवन्तः वक्तुम् अर्हन्ति पञ्चमी विभक्ति भवति। क्रोशं कुटिला सरित्, सरित् इत्युक्ते नदी भवति, एतदपि शुद्धं भवति। पापिने न धनं दद्यात्, एतदपि शुद्धं भवति, किन्तु कर्णः कृष्णाय अभिक्रुध्यति एतत् अशुद्धम् अस्ति। अतः सम्यक् विकल्पः किं भवति? तृतीय विकल्प एव अत्र सम्यक् भवति एव। अस्तु, परवर्ती प्रश्नं पश्यन्तु। शुद्धम् अस्ति मीनाक्षी पतिव्रता निर्दयी महाराजा। एतेषु चतुर्षु विकल्पेषु अत्र शुद्धम् उत्तरं किं भवति भवन्तः वक्तुम् अर्हन्ति एव। शुद्धम् अस्ति तेषु चतुर्षु विकल्पेषु किं भवति इति। मीनाक्षी पतिव्रता निर्दयी महाराजा। अत्र पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? शुद्धम् अत्र मीनाक्षी इति भवति, यतोहि पतिव्रता अत्र हर्षैकारः भवेत्। निर्दयी इति अत्र निर्दयी मध्ये किम् अस्ति? मन्ये हर्षै दीर्घैकार मध्ये प्रभेदः अस्ति। महाराजा अपि सम्यक् अस्ति इति चिन्तयामि। सम्यक् विकल्पः अत्र तथापि मीनाक्षी इति भवति, कदाचित् अशुद्धम् इति स्थाने शुद्धम् अभवत् इति चिन्तयामि। परवर्ती प्रश्नं पश्यन्तु। शुद्धम् अस्ति पुनरचना योच्छिन्ना निरूपमा निरूपमा। अत्र पश्यामः चेत् अत्र शुद्धम् उत्तरं किं भवति? अत्र शुद्धं भवति निरूपमा इति, अत्र शुद्धं भवति, यतोहि योच्छना इति भवेत् अत्र, स अनन्तरं न इति एतयोः योजनं भवेत्। निरूपमा इति न, निः प्लस् उपमा निरूपमा अथवा एवं भवेत्, अतः एतदपि अशुद्धं भवति। अतः शुद्धं विकल्पः अत्र निरूपमा इति भवति एव। परवर्ती प्रश्नः अस्ति थास् इत्यस्मिन् प्रथमे पुरुषे अस्ति। थास् इति प्रत्ययः, थास् इत्यस्मिन् प्रत्यये पुरुषः अस्ति, प्रथम द्वितीय मध्यम अन्य। अत्र सम्यक् विकल्पः किं भवति? मध्यम पुरुष इति। एतत् भवन्तः अवगच्छन्ति, स्मरन्ति अपि। लट् लकारस्य ये प्रत्ययाः सन्ति तिप्तस् झि, एतदेव एतस्मिन् भागे एव आगच्छति एव। अतः सम्यक् विकल्पः अत्र भवति मध्यम पुरुषः इति। परवर्ती प्रश्नः अस्ति रामः युक्तस्थाता अस्य सन्धियुक्तं पदं भवति। एतदपि बहु कन्फ्यूस् युक्त प्रश्नम् आसीत्। एतस्मिन् सन्दर्भे बहवः किं कृतवन्तः? चैलेंज कृतवन्तः एव। कश्चन वदति ए अस्ति, कश्चन बी, कश्चन सी। वास्तविकरूपेण सम्यक् उत्तरं भवति डी इति। एते सर्वे त्रयः एव शुद्धं भवन्ति। वास्तविकरूपेण वयं कश्चन ए इति वदति, बी इति वदति, किन्तु अत्र शुद्धं भवति सर्वे विकल्पाः। अत्र शुद्धं रामः युक्तस्थाता अस्य सन्धियुक्तं पदं भवति, इत्युक्ते विसर्गस्य स्थाने
दन्तसकारस्य अपि आगमनं भवति, तस्यापि मेलनं भवति। केषुचित् स्थानेषु विसर्गस्य अपि लोपो भूत्वा अपि योजनं भवति, संयोगः भवति। विसर्गपि यथावत् भवति, अनन्तरमपि लेखितुमपि पारयामः। अतः सम्यक् विकल्पः भवति सर्वे इति। एते सर्वे एव शुद्धम् उत्तरं भवन्ति। परवर्ति प्रश्नं प्रति गच्छामः। पितृ प्लस् आकृति इत्यत्र सन्धि विद्यते। पितृ प्लस् आकृति इत्यत्र सन्धि विद्यते। गुणः यण् दीर्घ अयादि। पश्यन्तु तत्र एतस्मिन् सन्दर्भे केचन अपि नाम किं चैलेंज अपि कृतवन्तः एव। बहूनां यण् इति एव आसीत् सम्यक् उत्तरं, किन्तु गुण इति अस्ति इति बहवः तत्र किं कृतवन्तः इत्युक्ते चैलेंज कृतवन्तः एव। किमस्ति एकवारं वदामि, पश्यन्तु। यण् सन्धि अयादि तु न भवति, यतोहि अत्र अयादि मध्ये अय आगमनं भवेत्, अतः पुनश्च ए ऐ एतेषामपि आवश्यकता अस्ति। ए ऐ ओ औ तद् भवति अयादि सन्धि, अतः एतत् अशुद्धं भवति। दीर्घ अपि न भवति। दीर्घ मध्ये किं भवति, ऋकारात् परं ऋकारस्य आगमनम्, अतः दीर्घसन्धि अपि अशुद्धं भवति। अतः अत्र कथं गुणसन्धि इति कुत्र भवति? गुण इति आगच्छति एव अकारात् परम् अन्य स्वरवर्ण, एतत् स्मरणे स्थापयन्तु। गुण तत्रैव भवति, अन्यथा भवन्तः शिक्षाशास्त्री छात्राणां कृते सन्धि इति सन्दर्भे अहं स्वतन्त्र कक्षां स्वीकृतवान्, तद् गत्वा वीडियो भवन्तः द्रष्टुम् अर्हन्ति। गुण कुत्र भवति? अनन्तरं यदि इ आगच्छति, उ आगच्छति अथवा रु आगच्छति, एतेषां स्थाने गुण भवति। किन्तु यण् कुत्र भवति? यण् इत्युक्ते अत्र आगच्छति इ अथवा उ अथवा रु, एतेषां वर्णानां परं यदि अन्य वर्णः आगच्छति, अन्य वर्ण इत्युक्ते अन्य स्वरवर्ण आगच्छति, यथा इ अनन्तरं यदि क्षणमेकम् इ अनन्तरं यदि अन्य स्वरवर्ण आगच्छति तत्र य इति वर्णस्य आगमनं भवति। उ परं यदि अन्य स्वरवर्ण आगच्छति ब आदेशः भवति। रु अनन्तरं यदि अन्य स्वरवर्ण आगच्छति तत्र र इति आगमनं भवति। लु अनन्तरं ल इत्यस्य आगमनं भवति। अतः अत्र किं भवति? रु अनन्तरं आ इत्यस्य आगमनम् अस्ति, अतः अत्र सन्धि भवति यण् सन्धि इति। गुणसन्धि अत्र न भवति। केचन अत्र चैलेंज कृत्वा दर्शितवन्तः अपि, कुतः ते उदाहरणानि प्राप्तवन्तः अपि अहं न जानामि। ते उदाहरणानि अपि दर्शितवन्तः। वास्तविकरूपेण अत्र सम्यक् विकल्पः अस्ति यण् सन्धि इति। परवर्ती प्रश्नं प्रति गच्छामः। यशः युक्त इच्छा, नवदश प्रश्नः अस्ति। यशः युक्त इच्छा, यशेच्छा, यसिच्छा, यसिच्छा, यश इच्छा, यश विसर्गः अस्ति, पुनश्च इच्छा इति अस्ति। पश्यामः चेत् अत्र प्रथमविकल्पः न भवितुम् अर्हति। किमर्थम् इत्युक्ते अत्र विसर्गस्य लोपः कुत्र भवति, अतः प्रथमविकल्पः अशुद्धं। यसिच्छा इति न भवति, अतः सम्यक् विकल्पः भवति यश इच्छा। विसर्गस्य लोपः भवति, अनन्तरं पूर्ववत् एव भवति। परवर्ती प्रश्नं प्रति गच्छामः। मामेव, मां युक्त एव मामेव, अत्र संहिता अस्ति। संहिता इत्युक्ते सन्धि अस्ति। वास्तविकरूपेण अत्र हल् सन्धि इति न भवति। केचन वदन्ति हल् सन्धि इति, किन्तु वास्तविकरूपेण तत् हल् सन्धि अन्तर्भुक्ते एव न आगच्छति। बुद्धिसन्धि अपि न भवति, वृद्धिसन्धि तत्रैव भवति। ऐ औ एतेषामेव वृद्धिः भवति एव, अर्थात् ए इत्यस्य वृद्धिः ऐ मध्ये भवति, औ इत्यस्य वृद्धिः भवति औ मध्ये एव। समासः अपि न भवति, अतः सम्यक् उत्तरं भवति संयोगः इति। एतयोः मां युक्त एव, एतयोः संयोगः न भवति, संयुक्तः भवति एव वास्तविकरूपेण, अतः सम्यक् विकल्पः अत्र संयोगः इति अस्ति। परवर्ती प्रश्नः अस्ति। वृद्धिसंज्ञायां कः वर्णः स्वीकृतः? वृद्धिसंज्ञायां कः वर्णः एतेषु स्वीकृतः अस्ति? ए ऐ ओ इ। पश्यामः चेत् यदि स्वरवर्णानां यदि भवन्तः क्रमं पश्यन्ति अथवा सन्धिविषये पश्यन्ति, अत्र सम्यक् विकल्पः भवति ऐ इति वर्णः, यतोहि ए इति वर्णस्य गुणः भवति, एतत् स्मरणे स्थापयतु। अनन्तरम् इ आगच्छति चेत् तेन एव किं भवति, ए इति वर्णस्य आगमनं भवति। ए इत्यस्य किं भवति, गुणः भवति, एतत् स्मरणे स्थापयन्तु। तथैव अ प्लस् उ मिलित्वा भवति ओकारः इति, एतदपि किं भवति, गुणः भवति एव। इत्यस्य दीर्घैकारस्य हर्षै प्लस् हर्षै इत्ययोः मिलनेन एव दीर्घैपन्नस्य आगमनं भवति। अतः सम्यक् विकल्पः किम् अस्ति, ए इति, क्षम्यताम् ऐ इति। ए इति वारं वारम् अहं वदामि, अत्र सम्यक् विकल्पः किम् अस्ति, ऐ इति। ऐ इति वर्णस्य एव किं भवति, अत्र वृद्धिः भवति। ए इत्यस्य गुणः, औ इत्यस्य गुणः, दीर्घ इत्यस्य वृद्धि, क्षम्यतां दीर्घ भवति। ऐ इति वर्णस्य एव अत्र वृद्धिसंज्ञा भवति। परवर्ती प्रश्नं पश्यन्तु। म वर्णस्य बाह्यप्रयत्नः नास्ति। म इति वर्णस्य बाह्यप्रयत्नः नास्ति। एतद् वास्तविकरूपेण कस्मात् सन्दर्भात् अस्ति, परिभाषाप्रकरणात् भवति एव। अत्यन्तं महत्त्वपूर्णं भवति एव वर्णप्रकरण, परिभाषाप्रकरण इति सर्वे। संवारः, नादः, घोषः, महाप्राणः। अत्र सम्यक् विकल्पः किं भवितुम् अर्हति, भवन्तः अपि वक्तुम् अर्हन्ति एव। तत् चित्रं यदि स्मरन्ति वर्णानाम् उच्चारणस्थानविषये, ते भवन्तः वक्तुम् अर्हन्ति। म वर्णस्य बाह्यप्रयत्नः
नास्ति। वर्णानाम् उच्चारणम् एव प्रयत्नः इति उच्यते। वास्तविकरूपेण प्रयत्नः अपि द्विविधम् अस्ति। एकं भवति आभ्यन्तरप्रयत्नः, अन्यम् एकं भवति बाह्यप्रयत्नः इति। आभ्यन्तरप्रयत्नेषु स्पष्टः, इसस्पष्टः, विवृतः, संवृतः एवं प्रकारेण ते विभक्ताः सन्ति। तद्वदेव किम् अस्ति पुनश्च बाह्यप्रयत्नः विबारः, श्वासः, अघोषः, संबारः, नादः, घोषः, अल्पप्राण, महाप्राण एवं प्रकारेण विभक्ताः सन्ति एव। अत्र एकमेकं विकल्पं पश्यन्तु। संबार मध्ये के वर्णाः सन्ति इत्युक्ते ह य र ल व। नादः मध्ये के आगच्छन्ति न्य व व न्य ण न म पुनश्च झ भ घ ढ ध। घोष मध्ये आगच्छन्ति ज ब ग ढ द पुनश्च अनुस्वारः। इतोपि अन्ते किं भवति महाप्राणः। महाप्राणवर्णे के सन्ति इत्युक्ते महाप्राणे के सन्ति वर्गस्य द्वितीयवर्णः, वर्गस्य चतुर्थवर्णः, पुनश्च उष्णवर्णः, अनुस्वारः, विसर्गः। अतः अल्पप्राणे एव केवलं म इत्यस्य एव प्रयोगः भवति, अन्येषु स्थानेषु नास्ति। अतः अत्र सम्यक् विकल्पः किम् अस्ति महाप्राण इत्येव शुद्धम् उत्तरं भवति। परवर्ती प्रश्नं प्रति गच्छामः। निम्नोक्तेषु सघोषवर्णः अस्ति वदति। सघोषवर्णः क्षम्यतां नास्ति, अस्ति इति उक्तवान्। वास्तविकरूपेण निम्नोक्तेषु सघोषवर्णः नास्ति। अत्र सम्यक् उत्तरं किं भवति? अत्र सम्यक् उत्तरं भवति स इति वर्णः इत्युक्ते तालव्य सकार। तालव्य सकार एव अत्र सम्यक् उत्तरं भवति। यतोहि एतत् कुत्र आगच्छति? अघोषवर्णे एव आगच्छति। इत्युक्ते उष्णवर्णः इत्युक्ते स श श पुनश्च विसर्ग, एते सर्वे अघोषवर्णाः सन्ति। सघोषवर्णाः अन्ये सर्वे एव आगच्छन्ति। अतः सघोषवर्णविषयं पूर्वमेव उक्तवान्, अतः पुनश्च अत्र चर्चां न करोमि। परवर्ती प्रश्नं प्रति गच्छामः। वेदपुरुषस्य घ्राणं वर्तते। वेदपुरुषस्य घ्राणं किम् अस्ति? सम्यक् उत्तरम् अत्र भवति व्याकरणं, क्षम्यतां शिक्षा इति। व्याकरणं मुखम् इति भवति। तत्र ब्रह्मवशात् एव तत्र मुखात् एव आगतम् एव, यतोहि व्याकरणसम्पर्के चर्चा भवति, अतः मुखात् व्याकरणमेव आगच्छति। अस्तु, अत्र सम्यक् विकल्पः किं भवति? शिक्षा इति एव वेदाङ्गपुरुषस्य किं भवति? घ्राणं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति अवर्गीय व्यञ्जनानि भवन्ति। वास्तविकरूपेण व्यञ्जनवर्णानां भागद्वयं कुर्वन्ति ते। एकं भवन्ति वर्गीय व्यञ्जन, अन्यम् एकं कुर्वन्ति अवर्गीय व्यञ्जनानि इति। अवर्गीय व्यञ्जनानां संख्या का अस्ति? वर्गीय व्यञ्जनानां संख्या भवति 25, अवर्गीयानां संख्या अस्ति 8। अवर्गीयानामपि भागद्वयं भवति। एकं भवति उष्णवर्णः, अन्यम् एकं भवति पुनश्च भवन्ति अन्तस्थवर्णः इति। इत्युक्ते उष्णवर्णः, अन्तस्थवर्णः एतयोः मेलनेन किं भवति? प्रायः तेषां संख्या भवति 8 इति। उष्णवर्णेषु भवन्तः अवगच्छन्ति एव स स स एते वर्णाः आगच्छन्ति। स स स अन्तस्थ य र ल व एव य र ल व एते चत्वारः एव आगच्छन्ति। अतः अन्तस्थवर्णानां क्षम्यताम् अवर्गीयव्यञ्जनानां संख्या भवति 8। अवर्गीयव्यञ्जनानाम् अपि भागद्वयं भवति। एकं भवति अन्तस्थ, अन्यम् एकं भवति उष्णवर्णः इति। परवर्ती प्रश्नं प्रति गच्छामः। 26 प्रश्नः अस्ति गौरी इति शब्दस्य का संज्ञा भवति? वास्तविकरूपेण एतत् किम् अस्ति? परिभाषा प्रकरणात् एव प्रश्नः आगच्छति। गौरी इति शब्दस्य का संज्ञा भवति? अत्र सम्यक् उत्तरं भवति नदी इति। स्त्रीलिङ्गान्त शब्देषु दीर्घैकार अथवा उकार यदि आगच्छति तत्र किं भवति? नदी संज्ञा इति भवति। तत्र सूत्रं भवति पाणिनीयसूत्रं युस्त्राख्यो नदी यथा स्त्री वधु इत्यादि। परवर्ती प्रश्नं पश्यन्तु। हस् प्रत्याहारे कति वर्णाः सम्मिलिताः? हस् इति प्रत्याहारे कति वर्णाः तत्र सम्मिलिताः भवन्ति? एतत्तु अस्माकं सिलेबस् मध्ये अपि नास्ति, किन्तु मया तु स्थापितमेव। तथापि भवन्तः पश्यन्तु अत्र सम्यक् उत्तरं किं भवितुमर्हति भवन्तः वक्तुम् अर्हन्ति एव। हस् इति प्रत्याहारे तत्र वर्णानां संख्या यदि वयं पश्यामः अथवा तत्र वर्णसंख्या भवति अत्र 20 इति। हस् इति प्रत्याहारे वर्णसंख्या भवति 20 इति। परवर्ती प्रश्नं पश्यतु। निम्नोक्तेषु संवारवर्णः अस्ति। पुनश्च भवन्तः पश्यन्तु किम् उच्चारणसन्दर्भात् एव प्रश्नः आगच्छति, अत्यन्तं महत्त्वपूर्णं भवति। क अनन्तरम् अस्ति स, पुनश्च अस्ति फ, अनन्तरम् अस्ति ह। प्रश्नं करोति संवारः। संवारमध्ये एतेषु वर्णः अस्ति क श फ ह। पश्यामः चेत् तत्र सम्यक् विकल्पः भवति संवारः वर्णे एव आगच्छति। ह य व र ळ एते पञ्चवर्णाः। ह य व र ळ एते पञ्चवर्णाः एव किं भवन्ति? संवार इत्यस्य एव अन्तर्भुक्ते आगच्छन्ति। सम्यक् विकल्पः अत्र ह इति अस्ति। पुनश्च स्मारयामि ह य र ळ व एते पञ्चवर्णाः एव संवार इत्यस्य एव अन्तर्भुक्ताः भवन्ति। परवर्ती प्रश्नं प्रति गच्छन्तु। रमाप्लष्टा इत्यस्य पदम् अस्ति। रमाप्लष्टा इति किं भवति? अत्र सम्यक् भवति रमया इति। एतत् भवन्तः
यत् शब्दात् परं यत् प्रत्ययः आगच्छति तस्मिन् सन्दर्भात् एव अस्ति। सु औजस् एतदेव भवति। रमा प्लस् टा टाभ्यां भिस्, अतः तत्रैव आगच्छति रमा प्लस् या रमा प्लस् टा रमया इति। अन्तिमप्रश्नः अस्ति 30 प्रश्नः पश्यन्तु। अन्यथेतः पदे सन्धिः अस्ति। यणसन्धि, गुणसन्धि, बुद्धिसन्धि, अयादिसन्धि। पश्यामः चेत् अत्र सम्यक् विकल्पः किम् अस्ति? अत्र किं भवति? 30 प्रश्ने गुणसन्धि भवति। गुणसन्धि अत्र सम्यक् विकल्पः गुण अस्ति। पदद्वयम् अस्ति अन्यथा जुक्त इतः, अन्यथा जुक्त इतः। अकारान्त परम् इकार आगच्छति चेत् तत्र गुणः एव भवति, अतः सम्यक् विकल्पः भवति गुणसन्धि इति। तर्हि मित्राणि एतदेव अद्यतनसत्रम् आसीत्। प्रश्नः अस्ति दीर्घै पुनश्च हर्षै इत्यत्र सन्धिः भविष्यति। दीर्घै अनन्तरं हर्षै एतयोः यदा मेलनं भवति तदा का सन्धिः भवति? सम्यक् उत्तरं भवति अत्यन्त सरलः प्रश्नः दीर्घसन्धिः इति। यतो अत्यन्त सरल अ पुनश्च आ एतयोः मेलनेन दीर्घ अ इ उ रु एते हर्षस्वरः सन्ति। एतेषां यदा मेलनं भवति पुनश्च अ इति वर्णनेन अ इति वर्णेन सह अ इति वर्णेन तदा सर्वदा दीर्घसन्धिः भवति एव। गुण कुत्र भवति इत्युक्ते अ अनन्तरं यदि अन्यस्वरवर्णः आगच्छन्ति यथा हर्षै हर्षै उ रु तर्हि एतेषां गुणः भवति एव। अ पुनश्च इ एतस्य आगमनेन ए इति भवति। अ अनन्तरं यदि उ आगच्छति चेत् ओ भवति, अनन्तरम् अर् इति आगच्छति एव रुस्थाने। एतत् तु अभवत् गुणविषये। अनन्तरम् अस्ति किम्? अयादि। अयादि सन्धि कुत्र भवति? एचो अयावः। क्षम्यताम्, एचो अयवायवः अर्थात् ए ऐ ओ औ उच्चारण सम्यक् रूपेण न भवति वास्तविकरूपेण। ए ऐ ओ औ यदि एतेषाम् आगमनं भवति तत्र एव अयादि सन्धि भवति। ए ऐ ओ औ एतेषां परं यदि अन्यस्वरवर्णः आगच्छन्ति चेत् तेषां व्यवस्थितरूपेण अय आय अव आव परिवर्तनं भवति। दीर्घविषये तु ज्ञातवन्तः एव, अनन्तरम् अग्रे गच्छामः। अत्र अस्ति पुनश्च सन्धिसन्दर्भात् एकः प्रश्नः अस्ति। अब्जः इति पदे सन्धिः अस्ति। अब्जः इति पदे का सन्धिः भवति? च्युत्वः, जषत्वः, परसवर्णः, चत्वः। एवं प्रकारेण चत्वारि विकल्पाः सन्ति। भवन्तः अपि अत्र वक्तुम् अर्हन्ति एव अत्र का सन्धिः भवति इति। अत्र सन्धिः भवति जषत्वः इति सन्धिः एव अत्र शुद्धं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। क्षणमेकम्। प्रश्नः भवति गब्यूतिः। गब्यूति इत्यत्र कः इत्यत्र को अर्थः? अहं सन्धि इति गच्छामः आसम् वक्तुं। गब्यूतिः इत्यस्य को अर्थः? कोशैकम् अर्थात् एककोशं। कोश इत्युक्ते तद् किं भवति अस्माकं परिसीमा इति वक्तुं शक्नुमः। मापक्षेत्रे मार्गस्य दूरता इति वक्तुं शक्नुमः एव। परवर्ती समये अस्ति कोश एकं, कोशद्वयं, कोशत्रयं, कोशचत्वारि। गब्यूतिः इति शब्दस्य अत्र अर्थं भवति कोशद्वयम् इति। कोशद्वयम् इति एव गब्यूतिः इति शब्दस्य अर्थं भवति। परवर्ती अस्ति 34 प्रश्नः। लक्ष्मीच्छाया अस्मिन् पदे किं सन्धिसूत्रं प्रयुक्तं? लक्ष्मीच्छाया अस्मिन् पदे किं सन्धिसूत्रं प्रयुक्तम्? अत्र भवन्तः द्रष्टुम् अर्हन्ति लक्ष्मीयुक्तछाया इति पदद्वयमेव अत्र भवति। लक्ष्मीच्छाया इत्यत्र का सन्धिः भवति? पश्यामः चेत् अत्र समीचीनविकल्पः किं भवति? तृतीयविकल्पः एव पदान्ताब्द एव अत्र सन्धिसूत्रमेव आगच्छति एव। परवर्ती प्रश्नं प्रति गच्छामः। द्राक्षाशवः पदस्य शुद्धविच्छेदः अस्ति। द्राक्षास्रवः इति एकः शब्दः अस्ति। तस्य सन्धिविच्छेदं यदा वयं कुर्मः तदा किं भवति इति प्रश्नं करोति एव। द्राक्षायुक्त अशवः, द्राक्षायुक्त आशवः। एवं प्रकारेण चत्वारि विकल्पाः सन्ति एव। अत्र पश्यामः चेत् शुद्धमुत्तरं किं भवति? द्राक्षास्रवः इति शब्दस्य अर्थं भवति द्राक्षा आशवः इति। शुद्धमुत्तरम् अत्र किं भवति? द्राक्षा आसवः इति। परवर्ती प्रश्नं प्रति गच्छामः। पुनर्वसु कस्य अपरनाम अस्ति? अति किञ्चित् अधिकं चर्चां न करोमि, यतोहि अत्यन्त सरलाः प्रश्नाः सन्ति, सन्धिसन्दर्भात् पुनश्च सन्ति, अतः सामान्यरूपेण उक्त्वा गच्छामि। पुनर्वसु कस्य अपरनाम अस्ति? कार्तयन, भरतराजस्य, पाणिनिः, नागेशस्य। समीचीनं विकल्पं किं भवति भवन्तः अपि वक्तुम् अर्हन्ति एव। पुनर्वसु कस्य अपरनाम भवति इत्युक्ते अत्र सम्यक् विकल्पः भवति क्षम्यतां कार्तेयनस्य। मुखात् पाणिनि इति आगतम् एव। पुनर्वसु इति कस्य अपरनाम अस्ति? कार्तेयनस्य एव अन्यनाम भवति पुनर्वसु इति। इतोपि
वार्तिककारः अपि सः भवति, पाणिनिसूत्रकारः भवति, भाष्यकारः पतञ्जलिः भवति। अतः एतत् सर्वं किञ्चित् स्मरणे स्थापयन्तु, परिभाषाप्रकरणे कदाचित् प्रश्नः अपि आगमिष्यति एव। परवर्ती प्रश्नः अस्ति दाधा इत्यस्य दाधा इत्यस्य भवति का संज्ञा भवति इति वास्तविकरूपेण प्रश्नः अस्ति। दाधा इत्यस्य का संज्ञा भवति? घ संज्ञा, घु संज्ञा, भ संज्ञा, टी संज्ञा। सम्यक् विकल्पः अत्र किं भवितुम् अर्हति? अत्र अपि भवन्तः वक्तुम् अर्हन्ति एव। दाधा इत्यस्य का संज्ञा भवति? सम्यक् विकल्पः अत्र किं भवति? दाधा एतयोः अत्र संज्ञा भवति। प्रश्नम् एकवारम् अवगच्छन्तु। दाधा इत्यस्य का संज्ञा भवति? अत्र सम्यक् विकल्पः भवति द्वितीयविकल्पः घु संज्ञा इति भवति। परवर्ती प्रश्नः अस्ति 38 लघुसिद्धान्त कौमुदी अनुसारं कति अभ्यन्तर प्रयत्नः भवति? अभ्यन्तर प्रयत्नः, बाह्य प्रयत्नः, एतयोः विषये गतदिने एकं नाम प्रश्नः आसीत्, तत्रापि अहं स्पष्टतां कृतवान्। पुनश्च अत्र रिपीट् न करोमि, भवन्तः द्रष्टुम् अर्हन्ति। पुनश्च परिभाषाप्रकरणम् इति संज्ञाप्रकरणम् इति वीडियो द्वयमपि उपलभ्यते। तत्र अभ्यन्तरप्रयत्नः, बाह्यप्रयत्नविषये सम्यक् रूपेण अहं बोधितवान्, तदपि भवन्तः गत्वा द्रष्टुम् अर्हन्ति। अत्र प्रश्नः अस्ति लघुसिद्धान्त कौमुदी अनुसारं कति अभ्यन्तरप्रयत्नाः सन्ति? अत्र सम्यक् विकल्पः किं भवति? 5 अभ्यन्तरप्रयत्नाः सन्ति। कदाचित् प्रश्नः आगमिष्यन्ति एव, अभ्यन्तरप्रयत्न बाह्यप्रयत्नविषये प्रश्नं करोति। परवर्ती प्रश्नः अस्ति कति अन्तस्थवर्णाः सन्ति? प्रश्नः भवति कति अन्तस्थवर्णाः सन्ति? 2, 3, 4, 1। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? 4 अन्तस्थवर्णाः सन्ति। व्यञ्जनवर्णसन्दर्भात् एव आगच्छति, संज्ञाप्रकरणात् इति वक्तुमपि शक्नुमः। संज्ञाप्रकरणे सः वदति व्यञ्जनवर्णानां भागद्वयं भवति, वर्गीय वर्गीय इति। अवर्गीये अपि भागद्वयं भवति, एकं भवति तद् अन्तस्थः, अन्यम् एकं भवति उष्णवर्णः इति। अन्तस्थवर्णस्य अन्तस्थ 4 अन्तस्थवर्णाः सन्ति। किं भवन्ति? य र ळ व, एवं प्रकारेण 4 नाम तत्र अन्तस्थाः सन्ति। स स सः इति एव ते अपि 4 उष्णवर्णाः सन्ति एव। परवर्ती प्रश्नः अस्ति उणादिसूत्रं धातुपाठः कस्य रचना अस्ति? उणादिसूत्रं धातुपाठः एतत् सर्वं कस्य रचना भवति? पाणिनि, वररुचि, रामचन्द्रः, नारायणभट्टः। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? पाणिनेः एव एतत् सर्वं भवति। उणादिसूत्रम् अथवा धातुपाठः एतत् सर्वं कस्य रचना भवति? पाणिनेः एव रचनां भवति। परवर्ती प्रश्नः अस्ति उदित वर्णाः सन्ति। प्रश्न वदति उदितः वर्णाः सन्ति। कु चु टु पु यर ळ व श श श सर्वे। पश्यामः चेत् अत्र उदिताः के सन्ति? अत्र आगच्छन्ति 5 वर्गाः, वर्गीयवर्णाः इत्युक्ते कु चु टु पु, एते भवन्ति अस्माकम् उदितवर्णाः। यर ळ व एते अन्तस्थवर्णाः, श श श उष्णवर्णाः सन्ति। अतः सम्यक् विकल्पः अत्र किं भवति? प्रथमविकल्पः एव कु चु टु पु एव, एतदेव अस्माकं शुद्धम् उत्तरं भवति। ख्यवर्णे संयोजनम् अस्ति। ख्यवर्णे कयोः संयोजनं भवति? अत्यन्त सरलः प्रश्नः अस्ति एव। क स एतयोः योजनम् एव भवति ख्यवर्णे। तादृश इतोपि भवन्तः एतदेव वक्तुं शक्नुवन्ति ज्ञ इति वर्णस्य वर्णस्य संयोजनं कथं भवति? पुनश्च त्र तु अत्यन्त सरलः अस्ति एव। अस्तु, अग्रे गच्छामः। लोपसंज्ञा विधायकं सूत्रं किं? लोपसंज्ञा विधायकसूत्रम् अस्ति। तस्य लोपः अदर्शनलोपः अथवा हलन्त्यं सर्वे। लोपसंज्ञा विधायकसूत्रं भवति, अत्यन्त परिभाषाप्रकरणात् अस्ति एव। अदर्शनलोपः इति सूत्रं भवति। तत् सूत्रानुसारं किं भवति? लोपसंज्ञा एव भवति एव। तत् सम्यक् विकल्पः अत्र भवति, द्वितीयविकल्पः एव। परवर्ती प्रश्नं प्रति गच्छामः। ए इत्यस्य कस्य अभावात् 12 भेदाः भवति? ए इति वर्णस्य कस्य अभावात् 12 वर्णाः भवन्ति? सम्यक् उत्तरं भवन्तः वक्तुम् अर्हन्ति एव। अत्र भवति हर्ष्व। सम्यक् विकल्पः अत्र किं भवति? ए इत्यस्य कस्य अभावात् 12 भेदाः भवति इत्युक्ते हर्ष्व इति शुद्धम् उत्तरम् अत्र आगच्छति एव। परवर्ती प्रश्नं पश्यन्तु। वकारस्य उच्चारणस्थानम् अस्ति। उच्चारणप्रयत्नः इति एकं स्वतन्त्र वीडियो अस्ति, तदपि भवन्तः द्रष्टुम् अर्हन्ति। वकारस्य उच्चारणस्थानम् अस्ति कण्ठोष्ठ, ओष्ठ, दन्तोष्ठ, कण्ठतालु। सम्यक् विकल्पः किं भवति? भवन्तः अपि वक्तुम् अर्हन्ति एव। वकारस्य उच्चारणं स्थानं भवति दन्तोष्ठम् इति।
परवर्ती प्रश्नं प्रति गच्छामः। स्वराणां बाह्यप्रयत्नः अस्ति, स्वराणां बाह्यप्रयत्नः किम् उच्यते एव इति प्रश्नं करोति एव। नादः, संवारः, उदात्तः, घोषः। अत्र सम्यक् विकल्पः किं भवति भवन्तः वक्तुं शक्नुवन्ति एव। अत्र सम्यक् विकल्पः भवति स्वराणां बाह्यप्रयत्नः भवति उदात्तः इति। परवर्ती प्रश्नं प्रति गच्छामः। किञ्चित् एतस्मिन् विषये स्पष्टतां करोमि पुनश्च यतोहि परिभाषाप्रकरणे किं प्रयत्नसन्दर्भात् बहवः प्रश्नाः भवन्ति एव, अतः सामान्यरूपेण तस्मिन् विषये एव चर्चा करणीया भवति। वयं तु जानीमः वर्णानां भिन्नभिन्नगणः भवति, स्वरानुसारम् उदात्त, अनुदात्त, स्वरित इति भागत्रयं भवति। कालभेदानुगुणम् एकमात्रकालः भवति, द्विमात्रकालः भवति, त्रिमात्रकालः भवति, ह्रस्व दीर्घ प्लुतानुगुणम्। उच्चारणस्थानानुसारं किं भवति, दशभागेषु व्यक्तः भवति। इत्युक्ते कण्ठतः उच्चारणं भवति, तालु, मूर्धा एवं प्रकारेण भवति। आभ्यन्तरप्रयत्नः पञ्चभागेषु व्यक्तः, बाह्यप्रयत्नः अष्टभागेषु व्यक्तः भवति। आभ्यन्तरप्रयत्ने किं किं भवति इत्युक्ते नाम स्पष्ट, ईषत् ईषद् बिभृत, बिभृत, संभृत। तद्वदेव अत्र बाह्यप्रयत्नसम्पर्कः अस्ति। बाह्यप्रयत्नः अष्टभागेषु विभक्तः भवति। बिबार, संवारः, श्वास, घोष, अघोष, अल्पप्राण, महाप्राण एवं प्रकारेण भवति एव। परवर्ती प्रश्नं गच्छन्तु। क्षणमेकम्। धातुवृत्ति कस्य रचना अस्ति? तो अत्र सम्यक् विकल्पः किं भवति, धातुवृत्ति इति कस्य रचना भवति इत्युक्ते माध्वाचार्यस्य एव धातुवृत्ति इति रचना भवति एव। परवर्ती प्रश्नः अस्ति। प्रौढमनोरमा इत्यस्य, प्रौढमनोरमा कस्य टीका अस्ति? क्षम्यतां, प्रौढमनोरमा कस्य टीका भवति? वासुदेव दीक्षितः, भट्टोचि दीक्षितः, नागेश भट्ट, कोऽपि न। पश्यामः चेत् तत्र किं भवति सम्यक् विकल्पः, प्रौढमनोरमा इति व्याकरणशास्त्रस्य कश्चन पुस्तकं भवति। तस्य किं वदति अत्र, प्रौढमनोरमा कस्य टीका अस्ति? वासुदेव दीक्षितः, भट्टोचि दीक्षितः, नागेश भट्ट, कोऽपि न। अत्र सम्यक् विकल्पः किं भवति, भट्टोचि दीक्षितः एव अत्र सम्यक् विकल्पः भवति एव। परवर्ती प्रश्नः अस्ति। रूतः इत्यस्य कति भेदाः? एतत् प्रश्नः एकं बहु कन्फ्यूस् युक्तं प्रश्नम् अस्ति। एतत् प्रश्नार्थम् अहं सर्वेषां कृते ग्रेस् एव दत्तवान् एव, तत्र प्रेषितवान्। किमर्थं सर्वे भिन्न प्रेषितवन्तः। कश्चन 12 इति प्रेषितवान् प्रमाणरूपेण, कश्चन 6 इति प्रमाणरूपेण प्रेषितवान्, कश्चन 30 इति प्रमाणरूपेण प्रेषितवान्। अतः त्रयः विकल्पः सम्यक् अस्ति इति अहं लिखित्वा तत्र स्थापितवान् एव। रूतः इत्यस्य कति भेदाः सन्ति? भवस्वी यदि कश्चन कुतचित् प्राप्नोति चेत् तद् भवन्तः अपि तद् वाट्सप् कर्तुम् अर्हन्ति। किन्तु वास्तविकरूपेण यदि वयं पश्यामः अत्र रूतः इत्यस्य कति भेदाः, 12 भेदाः इति एव अत्र शुद्धं भवति। तथापि यतोहि भिन्नपुस्तकेषु अपि उल्लिखितः भवति रूत इति 6 भेदाः, केषुचित् स्थानेषु 30 भेदाः, अतः स्वयमेव कन्फ्यूस् भवति एव। अस्तु, अग्रे पश्यामः। परवर्ती प्रश्नः अस्ति। अत इत्यस्य कति भेदाः? अत इत्यस्य कति भेदाः? 12, 6, 18, 2। पश्यामः चेत् तत्र समीचीनविकल्पः किं भवति? क्षणं। अत्र सम्यक् विकल्पः भवति अत इत्यस्य कति भेदाः? अत इत्यस्य 6 भेदाः भवन्ति एव। येषु शुद्धं वर्तते। पश्यामि केचन प्रश्नाः बहूनाम् अवबोधनं न भवति। येषां प्रश्नानाम् अवबोधनं न भवति अग्रिमसत्रे तेषां प्रश्नान् स्वतन्त्ररूपेण चर्चां कुर्मः एव। येषु शुद्धं वर्तते। हैरवट्, ख, फ, छ, ठ, थ, चट, तब्, न्यमगणनं, व इति नास्ति अत्र वास्तविकरूपेण। न्यमगणनं अशुद्धम् अस्ति मन्ये, न्यमगणनम् इति भवेत्, परिवर्तितम् अस्ति। ससर् इति अस्ति। अतः अत्र प्रश्नं करोति येषु शुद्धं वर्तते। संज्ञाप्रकरणात् एव अस्ति। यद् माहेश्वर 14 माहेश्वरसूत्राणि सन्ति तेषु एव प्रश्नः अस्ति एव। किं भवेत् अत्र शुद्धम् उत्तरं? शुद्धं भवति ख, फ, छ, ठ, थ, चट, तब्। एतत् शुद्धं भवति। अन्यस्तर सर्वेषु स्थानेषु सामान्यरूपेण परिवर्तितं भवति। हैरवट् मध्ये परिवर्तितं अशुद्धम् अस्ति। हैरवट् पुनश्च न्यमगणनम् इति भवेत्, ससर् ह इति भवेत् एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। प्रत्येक हल् वर्णस्य कति बाह्यप्रयत्नाः भवन्ति? प्रत्येकं हल् वर्णस्य कति बाह्यप्रयत्नाः भवन्ति? पश्यामः चेत् तत्र शुद्धम् उत्तरं किं भवति? प्रत्येक हल् वर्णस्य बाह्यप्रयत्नानां संख्या भवति एव 4 इति। परवर्ती प्रश्नं प्रति गच्छामः। ऋकारस्य कति भेदाः स्वीकृताः? सवर्णसंज्ञानन्तरं ऋकारस्य कति भेदाः स्वीकृताः?
सम्यक् विकल्पत्र किं भवति भवन्तः अपि वक्तुम् अर्हन्ति एव। ऋकारस्य भेदानां संख्या भवति चेत् तत् भवति 30 इति। परवर्ती प्रश्नं प्रति गच्छामः। ऋकारस्य कति भेदः? 30 भेदः इति। परवर्ती प्रश्नः अस्ति प्रादयः क्रियायोगे भवन्ति। प्र आदयः इति पदद्वयं भवति। प्र आदयः क्रियायोगे भवन्ति। यदा क्रियया सह प्र इत्यादि शब्दानां योजनं भवति तदा किं तद् उच्यते? तद् उच्यते उपसर्गः इति। प्रादयः क्रियायोगे उपसर्गः इत्येव उच्यते। अव्यानिना निपाताः न, अतः सम्यक् विकल्पः भवति उपसर्गः इति। कति उपसर्गाः सन्ति तेषां नाम च किं भवति तद् भवन्तः कमेण्ट् बाक्स् मध्ये अवश्यं वदन्तु एव। परवर्ती प्रश्नं प्रति गच्छामः। लृकारस्य 12 भेदः कस्मात् भावात् भवति? लृकारस्य 12 भेदः कस्मात् अभावात् इति प्रश्नं करोति। क्षम्यतां, लृकारस्य 12 भेदः कस्म अभावात् इति प्रश्नं करोति। अत्र पश्यामः चेत् सम्यक् विकल्पः भवति दीर्घभावात् इति। परवर्ती वर्णः अस्ति कौ सवर्णौ नास्त। कौ सवर्णौ नास्त। अत्र सम्यक् विकल्पाः सन्ति रुल् रु उ उ औ औ सर्पे। पश्यामः चेत् अत्र शुद्धम् उत्तरं किं भवति? अस्माकं शुद्धम् उत्तरं भवति औ औ सवर्णौ न। परवर्ती प्रश्नः अस्ति गीप् इत्यत्र डकारस्य इत् संज्ञायां केन भवति? गीप् इत्यत्र डकारस्य इत् संज्ञा केन भवति? चुटुना। परवर्ती समये वदति लसक्त तद्धितेन हलन्तेन न भवति। पश्यामः चेत् अत्र शुद्धम् उत्तरं किं भवति? लसक्त तद्धितेन इति भवति एव, तद्धितप्रयोगेन भवति। परवर्ती अस्ति संयोगः कतिविधः? संयोगः कतिविधः? द्विविधः, चतुर्विधः अथवा त्रिविधः, पञ्चविधः? संयोगः कतिविधः इति प्रश्नं करोति एव। क्षम्यताम्, एकं क्षणं। संयोग इत्युक्ते सन्धि इति अवगच्छन्तु एव। संयोगः कतिविधः? पश्यामः चेत् तत्र संयोगः त्रिविधः भवति। इत्युक्ते स्वर अच् हल् पुनश्च विसर्गः अथवा स्वर व्यञ्जन विसर्गः, एवं प्रकारेण त्रिविधः भवति एव। परवर्ती अस्ति हल् प्रत्याहारे ग्रहणं भवति। हल् प्रत्याहारे ग्रहणं भवति। हतः ह पर्यन्तं, हतः ल पर्यन्तं, हतः ह पर्यन्तं, हतः र पर्यन्तं, हतः ल पर्यन्तं। पश्यामः चेत् हल् इत्युक्ते व्यञ्जनवर्णः भवति। हल् इति प्रत्याहारे केषां ग्रहणं भवति इत्युक्ते हतः ह पर्यन्तम् एव ग्रहणं भवति। परवर्ती प्रश्नः अस्ति ऊण् प्रत्याहारे नकारस्य ग्रहणं भवति। पूर्वकारेण परणकारेण उभाभ्यां किमपि न। पश्यामः चेत् अत्र शुद्धम् उत्तरं किं भवति? अत्र ऊण् इत्यस्य प्रत्याहारे एकषष्टित्मक प्रश्नः यादि उदित कति? प्रश्नः भवति यादि उदितः कति? 8 25 2 40 33। अत्र पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? 33। यादि उदितानां संख्या भवति 33 इति तेषां संख्या भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। आद्यं कस्यार्थे रूढः? आद्यं कस्यार्थे रूढः इति प्रश्नं करोति। उपदेशार्थे, आद्य उच्चारणार्थे, मुनित्रयार्थे, सूत्रार्थं। पश्यामः चेत् अत्र सम्यक् विकल्पः भवति मुनित्रयार्थम् एव आद्यम् इति पदस्य प्रयुक्तम् अस्ति। आद्यम् इति पदं केषां कृते अस्ति? मुनित्रयं। मुनित्रयम् इत्युक्ते तत्र पाणिनि, पतञ्जलि, कार्तयन, एते भवन्ति संस्कृतव्याकरणस्य मुनित्रयम्। अतः एते नामस्मरणे स्थापयन्तु एव। परवर्ती प्रश्नः अस्ति पाणिनीयशिक्षा सम्बन्धः अस्ति। पाणिनीयशिक्षा कया सह सम्बन्धिता भवति? यजुर्वेदीय, ऋग्वेदीय, सामवेदीय, अथर्ववेदीय। पश्यामः चेत् तत्र समीचीनः विकल्पः भवति अस्माकं ऋग्वेदीयः। पाणिनीयशिक्षा अस्माकं ऋग्वेदेन सह सम्बन्धिता भवति। परवर्ती प्रश्नं प्रति गच्छामः। कति सन्धिस्वराः सन्ति? सन्धिस्वराणां संख्या का अस्ति? 8। प्रश्नस्य कति सन्धिस्वराः सन्ति? सन्धिस्वरः इत्युक्ते युक्तस्वरः इति वक्तुं शक्नुवन्ति एव। अत्र पश्यामः चेत् तत्र समीचीनः विकल्पः किं भवति? 8 इति। के सन्ति एकवारं पश्यन्तु। अ इ उ क्षणमेकम्। अ इ उ अनन्तरं भवति रु। एते 4 सन्ति किम् इत्युक्ते मूलस्वरः सन्ति, हर्षस्वरः। एतान् विहाय ये केऽपि स्वरः सन्ति ते भवन्ति सन्धिस्वरः।
यथा आ इति पश्यन्तु, आस्पि नाम दीर्घ भवति, अ इति वर्णस्य अनन्तरमेव आ इति आगच्छति। दीर्घै अपि भवतु, दीर्घौ अपि भवतु, अथवा रु भवतु, अनन्तरम् एतेषां परम् ए इति वर्ण भवतु, अ इति भवतु, ओ इति भवतु, औ इति भवतु, एते सर्वे किं भवन्ति, अस्माकं सन्धिस्वराः सन्ति। अतः अत्र सम्यक् विकल्पः किं भवति, अष्ट इति भवति। परवर्ती प्रश्नं प्रति गच्छामः। स्वरसम्बन्धितः कति बाह्यप्रयत्नाः सन्ति? बाह्ययत्नः इति अभवत्, वास्तविकरूपेण प्रयत्नः इति स्थाने स्वरः सम्बन्धितः कति बाह्यप्रयत्नाः सन्ति? 5, 3, 6, 11 एवं प्रकारेण तत्र 4 विकल्पाः सन्ति एव। सम्यक् विकल्पः भवन्तः वक्तुम् अर्हन्ति। स्वरः सम्बन्धितः कति बाह्यप्रयत्नः, अत्र सम्यक् विकल्पः भवति 3 इति। परवर्ती प्रश्नं प्रति गच्छामः। इतः भवन्तः प्राप्तुं शक्नुवन्ति, इतः भवन्तः परिभाषा अथवा संज्ञाप्रकरणात् प्रश्नः न आगमिष्यति। अत्र प्रत्यय पुनश्च कारक एतयोः सन्दर्भात् प्रश्नाः अधिकाधिकं भविष्यन्ति। ग्रहधातोः तप्रत्ययान्तरूपम् अस्ति। ग्रहधातोः तप्रत्ययान्तरूपं किम् अस्ति इति प्रश्नं करोति एव। अत्र पश्यामः चेत् सम्यक् विकल्पः किं भवति, गृहीतः इति। ग्रहयुक्तः अत्र सम्यक् विकल्पः भवति गृहीतः इति एव सम्यक् विकल्पः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। नकारान्त शब्देभ्यः स्त्रीत्वा विवक्षायाम। नकारान्त शब्देभ्यः स्त्रीत्व विवक्षायाम, अत्र सम्यक् विकल्पः किं भवति? पश्यामः चेत् अत्रापि तथैव सम्यक् विकल्पः भवति गिप् प्रत्यय इति। अत्र ग इति वर्णस्य आगमनं न स्यात्, येप् इति भवति, व अनन्तरं प। नकारान्त शब्दानाम् अनन्तरं किं यत् स्त्री प्रत्यय आगच्छति किम् उच्यते, गिप् प्रत्यय इति। स्त्री प्रत्यय भिन्न भिन्न रूपेण अस्ति। टाप् प्रत्यय इति, टाप् इति अस्ति, पुनश्च अनन्तरम् आगच्छति गिप् प्रत्यय, गीस् प्रत्यय, एवं प्रकारेण सन्ति। नकारान्त इत्युक्ते गच्छन्, गच्छन् इति नकारान्त अस्ति। एतस्य किं भवति, स्त्रीरूपं किं भवति, गच्छन्ति इति भवति, अवगच्छन्ति किल। अतः तदैव किम् उच्यते, गिप् प्रत्यय इति उच्यते एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः वदति दृढ प्लस् इष्टन्। दृढ प्लस् इष्टन् अत्र किं भवति? पश्यामः चेत् अत्रापि तथैव सम्यक् विकल्पः भवति दृढिष्ठ इति। दृढ प्लस् इष्टन् दृढिष्ठ इति एव शुद्धं भवति। ह्रस्वस्य पिति कृति तुक् सूत्रेण भवति। ह्रस्वस्य पिति कृति तुक् सूत्रेण भवति। पित् तुक् ह्रस्व तुक् वक्तुम् अर्हन्ति एव। अत्र किं भवितुम् अर्हति, सम्यक् विकल्पः ह्रस्वस्य पिति कृति तुक् इति सूत्रेण भवति। तुक् इति एव प्रत्ययस्य आगमनं भवति। परवर्ती प्रश्नः अस्ति तप्रत्ययः कस्मिन् अर्थे भवति? तप्रत्ययस्य व्यवहारः कस्मिन् अर्थे भवति? भावे, कर्तु, कर्म अथवा भावकर्मयोः। पश्यामः चेत् तप्रत्ययस्य प्रयोगं वयं भाववाच्ये भवति, पुनश्च कर्मवाच्ये भवति। तप्रत्ययस्य प्रयोगं भवन्तः भाववाच्ये कर्मवाच्ये उभयक्षेत्रे कर्तुम् अर्हन्ति एव। अतः सम्यक् विकल्पः भवति अत्र ऑप्शन डी इति। तथैव त यथा अस्ति तथैव भवति तबतु इति। तबतु प्रत्ययः अपि किं भवति, केवलं कर्तृवाच्ये प्रयुक्तं भवति एव। तबतु प्रत्ययोः नाम अपि एकं भवति परिभाषा प्रकरणे, सा भवति निष्ठा इति। निष्ठा इति कथनेन तबतु प्रत्ययोः एव ज्ञानम् आगच्छति एव। परवर्ती प्रश्नं प्रति गच्छामः। 71 प्रश्नः अस्ति वरिष्ठः इत्यत्र मूलशब्दः अस्ति। वरिष्ठ इति शब्दे मूलशब्दः किं भवति? वर, उरु, गुरु, बरी। अत्र पश्यामः चेत् अत्र किं भवति, सम्यक् उत्तरं भवति अस्माकं। वरिष्ठ इत्यत्र अस्माकं किं भवति, मूलशब्दः किं भवति, उरु इति भवति, पुनश्च वर अपि केषुचित् स्थानेषु उल्लिखितः अस्ति। नाम उभयत्रापि उभय उत्तरमपि शुद्धं भवति। केषुचित् स्थानेषु वर इति उल्लिखितः अस्ति, केषुचित् स्थानेषु उरु इति लिखितम् अस्ति। तथा भवन्तः यदि परीक्षायां प्रश्नं पृच्छति चेत् उरु इति स्थाने एव गच्छन्तु एव। परवर्ती प्रश्नः अस्ति अस् धातु। अस् धातु शत्रुप्रत्यये पुल्लिङ्गे रूपं स्यात्। अस् धातोः पुल्लिङ्गे किं रूपं भवति इति प्रश्नं करोति। शत्रुप्रत्यये यदा योगो भवति असन्, सन्, शत्, अशत्। पश्यामः चेत् अत्र किं भवति, सम्यक् विकल्पः सन् इति। अस् धातु शत्रुप्रत्यये किं भवति, सन् इति प्रत्यये एव, सन् इति पुल्लिङ्गरूपमेव भवति यदा शत्रुप्रत्ययस्य युक्तं भवति। शत्रुप्रत्ययस्य रूपत्रयं भवति। एकं भवति नपुंसकलिङ्गे, पुल्लिङ्गे, स्त्रीलिङ्गे। पुल्लिङ्गे तु भवन्तः ज्ञातवन्तः किं भवति, सन् इति भवति, किन्तु स्त्रीलिङ्गे किं भवति, सति इति भवति। तद्वदेव नपुंसकलिङ्गे किं भवति, सत् इति भवति।
एतत् सर्वं स्मरणे स्थापनीयं, यतोहि परीक्षायां कदाचित् प्रश्न कीदृशं भवितुम् अर्हति। अस् धातुः शत्रुप्रत्यये किं भवति, पुल्लिङ्गे सन् इति भवति, किन्तु स्त्रीलिङ्गे सति इति आगच्छति। तद्वदेव नपुंसकलिङ्गे सति इति भवति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। तथैव प्रत्यय पुनश्च कारकसम्बन्धी एव अधिकाधिकप्रश्नाः भविष्यन्ति एव। स्त्रीप्रत्यय अन्तेषु अशुद्धं वर्तते। स्त्रीप्रत्यय पदेषु, अत्र अन्तेषु इति अभवत्, स्त्रीप्रत्यय पदेषु अशुद्धं वर्तते। त्रिपादी, अष्टाध्यायी, दशरथी, त्रिफली। पश्यामः चेत् तो निम्नोक्तेषु ये स्त्रीप्रत्ययान्त शब्दाः सन्ति तेषु कः शब्दः एव अशुद्धं भवति इति अत्र प्रश्नं करोति। त्रिपादी, अष्टाध्यायी, दशरथी, त्रिफली। अत्र पश्यामः चेत् अत्र सम्यक् उत्तरं भवति त्रिफली एव अशुद्धम् अस्माकम् उत्तरं भवति। अष्टाध्यायी, अष्टानाम् अध्यायानां समाहार अष्टाध्यायी भवति, किन्तु त्रिफली अत्र अशुद्धम् उत्तरं भवति, अथवा अशुद्धं वर्तते त्रिफली इति शब्दमेव। परवर्ती प्रश्नं प्रति गच्छामः। प्रश्ने वदति णबुल प्रत्ययात् निष्पन्न अशुद्ध पदम् अस्ति। णबुल प्रत्ययात् निष्पन्न अशुद्धं पदम् अस्ति। छेदकः, जायकः, क्षारकः, यामकः। अत्र सम्यक् उत्तरं यदि पश्यामः चेत् अत्र सम्यक् उत्तरं किं भवति, यामकः इति एव अस्माकं सम्यक् उत्तरं भवति। यामकः इति शब्दः अस्माकं सम्यक् उत्तरं भवति। हरितिमा इत्यत्र प्रत्ययः अस्ति। हरितिमा इति शब्दे कः प्रत्ययः भवति? इमा, इमच्, इमनिच्, यसुन्। पश्यामः चेत् अत्र किं भवति सम्यक् उत्तरं, हरितिमा इत्यत्र प्रत्ययः आगच्छति अस्माकं इमचित् इति प्रत्ययः एव आगच्छति, इमनिच्। परवर्ती प्रश्नः अस्ति, स्त्रीप्रत्ययाः सन्ति। स्त्रीप्रत्ययानां संख्या का अस्ति? 5, 8, 9, 7। अत्र प्रश्नं करोति स्त्रीप्रत्ययानां संख्या का अस्ति इति। सम्यक् विकल्पः किं भवति? अत्र स्त्रीप्रत्ययानां संख्या भवति 8 इति। स्त्रीप्रत्ययानां संख्या भवति 8 इति। यथा टाप् प्रत्ययः अस्ति, गिप् प्रत्ययः अस्ति, गिस् प्रत्ययः अस्ति, एवं प्रकारेण 8 स्त्रीप्रत्ययाः सन्ति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। 77 प्रश्नः अस्ति। गरियान् इत्यत्र मूलशब्दः कः? गरियान् इत्यत्र मूलशब्दः कः? गर, गरि, गुरु, गर्व। भवन्तः यत्र वक्तुम् अर्हन्ति गरियान् इति शब्दे अत्र मूलशब्दः कः अस्ति? पश्यामः चेत् अत्र किं भवति, सम्यक् उत्तरं भवति अस्माकं गरियान् इति शब्दे अत्र मूलशब्दः भवति गरि इति। अत्र प्रत्ययः कः अस्ति भवन्तः अग्रे वक्तुमपि अर्हन्ति एव। गरियान् इत्यत्र मूलशब्दः तु गरि भवति, किन्तु गरियान् इत्यत्र कः प्रत्ययः अस्ति? भवन्तः एतद् उत्तरं कमेण्ट् बाक्स् मध्ये वदन्तु। परवर्ती प्रश्नः अस्ति, गोपुरीसिम् इत्यर्थे प्रत्ययः स्यात्। गोपुरीसम् इत्यर्थे प्रत्ययः स्यात्। इष्टन्, यसुन्, इमनिच्, मयट्। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? अत्र गोपुरीसन् इत्यर्थे प्रत्ययः भवति मयट् प्रत्ययः इति। एतत् स्मरणे स्थापयन्तु, अत्र प्रत्ययः आगच्छति मयट् प्रत्ययः इति। परवर्ती प्रश्नः अस्ति, रोगिणी इत्यत्र प्रत्ययः भवति। रोगिणी इत्यत्र कः प्रत्ययः अस्ति? णि, गीप्, गीस्, टाप्। रोगिणी इत्यत्र कः प्रत्ययः भवति? पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? गीप् प्रत्ययः इति भवति। रोगिणी इति पुल्लिङ्गः अस्ति, तस्यैव स्त्रीलिङ्गरूपं भवति रोगिणी इति। टाप् प्रत्ययः आगच्छति चेत् आकारः आगच्छति। अतः सम्यक् उत्तरम् अत्र किं भवति? गीप् प्रत्ययः इति शुद्धम् एव उत्तरं भवति एव। परवर्ती प्रश्नः अस्ति, तस्य विकारार्थे प्रत्ययो भवति। यस्य तस्य विकारार्थे प्रत्ययः भवति। यत्र विकारः भवति तत्र कः प्रत्ययः भवति? यथा इच्छार्थे सन् प्रत्ययः भवति, तथैव विकारार्थे कः प्रत्ययः भवति? पश्यामः चेत् तत्र शुद्धम् उत्तरं किं भवति? मयट् प्रत्ययः इति भवति। शुद्धम् उत्तरम् अत्र आगच्छति मयट् प्रत्ययः इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। एतेषु व्याकरणस्य मुनित्रयेषु कः नास्ति? व्याकरणशास्त्रे मुनित्रयः सन्ति, प्रसिद्धं भवति। मुनित्रयं नमस्कृत्य इति अपि प्रसिद्धं वाक्यमपि भवति। मुनित्रयं, एतेषु मुनित्रयेषु व्याकरणशास्त्रस्य मुनित्रयेषु कः नास्ति? पाणिनि, पतञ्जलि, कात्यायन, वरदराजः। पश्यामः चेत् तत्र सम्यक् विकल्पः भवति वरदराजः एव मुनित्रयेषु न आगच्छति। पाणिनि भवति सूत्रकारः, अष्टाध्यायी इति ग्रन्थस्य रचनाकारः भवति पाणिनि।
तस्य वार्तिककारः भवति कार्तेयन, अतः कार्तेयन अपि मुनित्रयेषु आगच्छति एव। परवर्ती समये आगच्छति भाष्यकारः, भाष्यकारः भवति पतञ्जलि। अतः एवं प्रकारेण त्रिषु मुनिषु एव एतेषाम् आगमनं भवति, किन्तु भरद्वाजः एतेषु एव न आगच्छति। अतः सम्यक् उत्तरं भवति अत्र भरद्वाजः इति। परवर्ती प्रश्नः अस्ति अधिसिंस्था धातुसूत्रप्रयोगे कस्मिन् विभक्ते प्रयोगः भवति? यदि आगच्छति अधिसिंस्था धातु सूत्र प्रयोगे, अधि इति अस्ति, एतद् उपसर्ग अस्ति, किन्तु सिंह स्था धातु अस्ति, सिंह धातु अस्ति। अधि उपसर्गात् परं यदि सिंह अथवा स्था धातु आगच्छति तर्हि तस्मिन् स्थाने का विभक्ति भवति? द्वितीया, तृतीया, द्वितीया, तृतीया, चतुर्थी, पञ्चमी। पश्यामः चेत् तत्र किं भवति? सम्यक् विकल्पः अधि सिंह स्था एतेषां धातुयोगे अस्माकं विभक्ति भवति द्वितीय विभक्ति इति। एतत् स्मरणे स्थापयन्तु। अधि सिंह स्था धातु योगे सर्वदा द्वितीय विभक्ति एव भवति। परवर्ती प्रश्नं प्रति गच्छामः। प्रकृति आदिभ्य उपसंख्यानं सूत्रं कस्मिन् विभक्ते प्रयुक्तम्? अत्र सूत्रं वदति प्रकृति आदिभ्यः उपसंख्यानम्, एतत् सूत्रं कस्मिन्? प्रकृति आदिभ्य उपसंख्यानं कुत्र, अर्थात् एतत् कुत्र आगच्छति इति प्रश्नं करोति। सम्यक् विकल्पः भवति तृतीय विभक्ति मध्ये। प्रकृति, स्वभाव, सुख, दुःख एवं प्रकारेण केचन शब्दाः सन्ति, तेषां शब्दानां योगे सर्वदा किं भवति? तृतीय विभक्ति भवति एव। ते शब्दाः च के भवन्ति तद् कमेण्ट् बाक्स् मध्ये वदन्तु। यथा अहं प्रकृति इति उक्तवान्, सुखम् इति उक्तवान्, स्वभाव इति उक्तवान्, नाम इति उक्तवान्, एतेषां शब्दानां क्षेत्रे सर्वदा तृतीय विभक्ति भवति। ते च शब्दाः के? तद् भवन्तः निश्चयेन किं कुर्वन्तु तत् कमेण्ट् बाक्स् मध्ये वदन्तु। अग्रे गच्छामः। परवर्ती प्रश्नः अस्ति हेतुवाची शब्दे का विभक्ति? इतः भवन्तः कारक सन्दर्भीयाः एव प्रश्नाः प्राप्स्यन्ति एव। हेतुवाची शब्दे का विभक्ति भवति? तृतीया, चतुर्थी, पञ्चमी, षष्ठी। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? हेतुवाची शब्देषु अस्माकं सर्वदा किं भवति? प्रत्ययद्वयं, क्षम्यतां, विभक्तिद्वयम् आगच्छति। एकं भवति तृतीया, अन्यम् एकं भवति पञ्चमी। केषुचित् जनाः षष्ठी इति किमर्थं प्रेषितवन्तः अहं तदपि न अवगच्छामि। अधिकाधिकः तृतीय विभक्त्याः एव प्रयोगं भवति। हेतुवाचक शब्देषु अधिकाधिकः तृतीय विभक्तेः प्रयोगं भवति। केषुचित् स्थानेषु पञ्चमी इति दृश्यते एव। सम्यक् विकल्पः उभयं भवितुम् अर्हति। परवर्ती प्रश्नं प्रति गच्छामः। अभिनि उपसर्गपूर्वकम्, अभिनि उपसर्गद्वयपूर्वकं का विभक्ति भवति? अभिनि एतत् उपसर्गद्वयं भवति। एतयोः आगमनं यदा भवति तदा का विभक्ति भवति? अभिनि उपसर्गात् अनन्तरं किं भवति? बस् धातु इति भवति। अभिनिविशते, क्षम्यतां, बिस् धातु इति आगच्छति। अतः तत्र वदति अभिनिविशते द्वितीय विभक्ति भवति। स्मरणे स्थापयन्तु। अभिनि एतत् द्वयम् उपसर्गद्वयं भवति। एतयोः परं सर्वदा बिस् धातु आगच्छति। अतः तत्र सम्यक् विकल्पः किं भवति? द्वितीय विभक्ति भवति एव। अभिनि उपसर्गद्वयं पूर्वकं द्वितीय विभक्ति भवति। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः किम् अस्ति पश्यन्तु। कर्मवाच्ये भाववाच्यस्य वा अनुक्ते कर्तरि का विभक्ति भवति? एतदेव भवन्तः अवगन्तुम् अर्हन्ति। अनुक्ते कर्तरि, अनुक्ते कर्तरि इति कुत्र आगच्छति? नाम तृतीय विभक्ति मध्ये आगच्छति। किं भवति तत्र? कर्मवाच्ये अथवा भाववाच्ये यदि वाक्यं भवति तत्र किं भवति? अनुक्ते कर्तरि भवति। अनुक्ते कर्तरि तृतीया इति आगच्छति। तो आप्शन् अत्र बी भवति एव शुद्धम् उत्तरम्। तत्र एकं सामान्यरूपेण एव स्मरणे स्थापनीयं। यथा एकं वाक्यम् अस्ति, सः, क्षम्यताम्, अहं चन्द्रं पश्यामि इति कर्तृवाच्ये अस्ति। एतस्य कर्मवाच्ये यदा परिवर्तनं भवति, मया चन्द्रः दृश्यते, अत्र मया इति स्थाने एव किं भवति? अनुक्ते कर्तरि तृतीया इति वयं लिखामः एव। तद्वदेव भाववाच्ये भवति, मया दृश्यते। एवं प्रकारेण मया एवं प्रकारेण किं भवति? अधिकाधिकः एव वाक्यानां प्रयोगः भवति एव। अतः अनुक्ते कर्तरि तृतीया इति कुत्र आगच्छति एव? तृतीय विभक्ति मध्ये एव आगच्छति एव। तत्र अनुक्ते कर्तरि तृतीया आगच्छति चेत् तद् वाक्यं सर्वदा कर्मवाच्ये अथवा भाववाच्ये भवति। परवर्ती प्रश्नः अस्ति प्रभृति ऋते बहि च शब्दानां योगे का विभक्ति भवति? प्रभृति ऋते बहि, एतत् पश्यन्तु। ऋते इति पदमेव द्वितीय विभक्ति मध्ये आगच्छति, पञ्चमी विभक्ति मध्ये आगच्छति, किन्तु प्रभृति बहि एतद्वयम् एकं निर्दिष्टं भवति। अतः प्रभृति पुनश्च बहि एतयोः आगमनं शब्दानां योगे का विभक्ति भवति?
पश्यामः चेत् तत्र प्रभृति ऋते बहि एतेषां शब्दानां योगे पञ्चमी विभक्ति भवति। स्मरणे तत् किञ्चित् स्थापयन्तु। प्रभृति ऋते बहि एतेषां शब्दानां योगे सर्वदा पञ्चमी विभक्ति एव अस्माकम् आगच्छति एव। तथा इतोपि के पञ्चमी विभक्ति युक्त शब्दाः सन्ति तान् भवन्तः एतत् कमेंट बॉक्स मध्ये वक्तुम् अर्हन्ति। परीक्षा दृष्ट्या अपि अत्यन्तं महत्त्वपूर्णं भवति। परवर्ती प्रश्नः अस्ति 88 इति प्रश्नः भवति। तरप् यसुन् च प्रत्यय योगे का विभक्ति भवति? तरप् प्रत्यय आगच्छति, यसुन् प्रत्यय आगच्छति, एतेषां प्रत्ययानाम् आगमने का विभक्ति भवति? द्वितीय विभक्ति, तृतीय विभक्ति, पुनश्च वदति चतुर्थी विभक्ति, अनन्तरं वदति पंचमी विभक्ति। तरप् यसुन् अथवा एतेषां प्रत्ययानाम् आगमने सर्वदा अस्माकं पंचमी विभक्ति भवति। एतत् स्मरणे स्थापनीयं। तरप् यसुन् इत्यादि प्रत्ययानां योगे सर्वदा पंचमी विभक्ति एव भवति। तथा अपर एकः अपि प्रत्ययः भवति, तद् भवति तसिल् प्रत्ययः। तसिल् प्रत्ययस्य अपि आगमने अपि प्रत्यय सर्वदा किं भवति? पंचमी विभक्ति एव भवति। एतत् किञ्चित् स्मरणे स्थापनीयं। कदाचित् किञ्चित् कारक नाम अन्ते प्रविशति चेत् एतादृशः प्रश्नाः अपि भवितुम् अर्हन्ति। व्याकरणे एव किं भवति? परीक्षायां मुख्य अंशः भवति। यथा अन्ये नाम सर्वेषां समानरूपेण भवति। मनोविज्ञानसम्बन्धीय प्रश्नाः आगच्छन्ति, यदि अत्यधिक कष्टं चेत् सर्वेषां कृते कष्टं भवति। किन्तु व्याकरणे एव एतादृशः अंशः अस्ति, यः अंशः अन्यान् अपि अग्रे नेतुम् अर्हति। अतः व्याकरणक्षेत्रे भवन्तः किञ्चित् दक्षः भवन्तु इति एव आशयः भवति। यस्मिन् स्नेहः क्रियते तस्मिन् का विभक्ति भवति? यस्मिन् स्नेहः भवति तत्र का विभक्ति भवति? चतुर्थी, पंचमी, षष्ठी, सप्तमी। यस्मिन् स्नेहः क्रियते तस्मिन् का विभक्ति भवति? पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? यत्र स्नेहः भवति तत्र सप्तमी विभक्ति एव भवति। यस्मिन् स्नेहः भवतु, श्रद्धा भवतु इत्यादि स्थानेषु विश्वासः, अनुरक्तः, विरक्तः, कुशलः, दक्षः एतादृशाः शब्दाः सन्ति। तेषु क्षेत्रेषु अपि किं भवति? सप्तमी विभक्ति एव भवति। एतत् स्मरणे स्थापनीयं। सप्तमी विभक्ति मध्ये नाम किं कारकं भवति? सप्तमी विभक्ति मध्ये आगच्छति अस्माकम् अधिकरणकारकम् इति। अतः एतदपि स्मरणे स्थापनीयं। यस्मिन् स्नेहः क्रियते अर्थात् यत्र स्नेहः भवति तस्मिन् पदे एव किं भवति? सप्तमी विभक्ति भवति। अर्थात् यत्र स्नेहः, यत्र इत्युक्ते यदि रामस्य निकटे स्नेहः अस्ति तर्हि राम इति शब्दे एव सप्तमी विभक्ति भवति। परवर्ती प्रश्नः अस्ति, समान प्रश्न पुनश्च अस्ति। श्रद्धा विश्वास योगे च का विभक्ति भवति? एकं भवति श्रद्धा भवति अथवा विश्वास भवति, तेषु क्षेत्रेषु का विभक्ति भवति इति प्रश्नं करोति एव। द्वितीय, पंचमी, पुनश्च वदति षष्ठी, परवर्ती समये वदति सप्तमी। वदति श्रद्धा विश्वास एतेषां योगे का विभक्ति भवति? पश्यामः चेत् तत्र किं भवति? अत्र तदेव सम्यक् उत्तरं भवति अस्माकं सप्तमी विभक्ति इति भवति। श्रद्धा विश्वास च योगे सर्वदा सप्तमी विभक्ति भवति। अर्थात् यत्र श्रद्धा इत्युक्ते कुत्र न यत्र श्रद्धा भवति अथवा यत्र विश्वासः भवति तस्मिन् पदे एव भवति। अर्थात् मम विश्वासः रामे अस्ति अथवा मम श्रद्धा किं भवति? गणिते अस्ति अथवा संस्कृते अस्ति चेत् संस्कृते इति शब्दे एव सप्तमी विभक्ति भवति। संस्कृते इति अथवा राम इति शब्दे एव किं यदि मम विश्वासः भवति चेत् तत्रैव सप्तमी विभक्ति भवति। अतः एतत् स्मरणे स्थापयन्तु। श्रद्धा विश्वास योगे च का विभक्ति इत्युक्ते सप्तमी विभक्ति भवति। परवर्ती प्रश्नः अस्ति, ध्रुवं पाये अपादानं सूत्रस्य उदाहरणम् अस्ति। अत्र पंचम विभक्तियुक्तं सूत्रम् अस्ति। ध्रुवं पाये अपादानम् इति। अपादानम् इति श्रुत्वा भवन्तः अवगच्छन्ति यत् पंचम विभक्ति इति आगच्छति एव, यतो हि अपादानकारके पंचमी भवति। ध्रुवं प्राये अपादानं सूत्रस्य उदाहरणम् अस्ति। छात्र शिक्षकात् पठति, महेशः पापात् जुगुप्सते, वृक्षात् फलं पत्रं पतति, नृपः दृष्टात् रक्ष्यति। नृपः दृष्टात् रक्ष्यति। पश्यामः चेत् वृक्षात् अत्र सम्यक् विकल्पं यदि वयं पश्यामः अत्र भवति सम्यक् विकल्पं वृक्षात् पत्रं पतति। यत्र सम्यक् विकल्पं भवति वृक्षात् पत्रं पतति। ध्रुवं पाये अपादानम् इति सूत्रस्य अत्र उदाहरणं किं भवति? वृक्षात् पत्रं पतति। सूत्रस्य यदि सामान्यरूपेण अर्थं वयं पश्यामः चेत् किं भवति इत्युक्ते स्थिरवस्तुतः एव भिन्नं भवति तदेव आगच्छति। अतः ध्रुवम् इत्युक्ते स्थिरम्, अपाये अपादानं भिन्नं भवति। अतः सम्यक् विकल्पः अत्र वृक्षात् पत्रं पतति इति। अन्येषां भिन्नं भिन्नम् अर्थं भवति एव। प्रकृति आदि क्रिया विशेषण शब्देषु का विभक्ति? प्रकृति आदि क्रियाः विशेषण शब्देषु का विभक्ति भवति? द्वितीया, तृतीया, चतुर्थी अथवा षष्ठी
एवं प्रकारेण चत्वारि विकल्पाः सन्ति। प्रश्नं करोति अत्र प्रकृति आदि क्रिया विशेषण शब्देषु का विभक्ति भवति इति। भवन्तः अपि सम्यक् उत्तरम् अत्र किं भवति वक्तुम् अर्हन्ति एव। प्रकृति आदि क्रियाणां विशेषण शब्देषु का विभक्ति। पश्यामः चेत् अत्र सम्यक् विकल्प किं भवति प्रकृति आदि क्रियाणां विशेषण शब्देषु चतुर्थी विभक्ति भवति। अत्र सम्यक् विकल्प भवति चतुर्थी विभक्ति इति। अस्तु परवर्ती प्रश्नं प्रति गच्छामः। रुच्यर्थानां प्रियमाणः सूत्रेण का विभक्ति। रुचि अर्थानां प्रियमाणः, प्रियमाण अर्थात् यत्र प्रिय भवति तत्र का विभक्ति भवति। द्वितीया तृतीया चतुर्थी पंचमी। रुच्यार्थानां प्रियमाणः सूत्रेण का विभक्ति भवति। पश्यामः चेत् तत्र अत्यन्त सरलः प्रश्नः अस्ति, चतुर्थी इति एव शुद्धम् उत्तरं भवति। रुच्यर्थक नाम शब्दानां योगे सर्वदा चतुर्थी विभक्ति भवति। तद्वदेव स्पृहयति क्रुद्ध द्रुः इत्यादि क्षेत्रे अपि चतुर्थी विभक्ति प्रयोगः भवति। दा धातु क्षेत्रे अपि चतुर्थी विभक्ति भवति एव। अस्तु परवर्ती प्रश्नं प्रति गच्छामः। 24 प्रश्नः अस्ति। प्रश्ने अत्र उल्लिखितः भवति कालिदासः श्रेष्ठः अस्ति रूपं कस्मिन् सूत्रेण निष्पद्यते। कालिदासः श्रेष्ठः अस्ति इति रूपं कस्मिन् सूत्रेण निष्पद्यते। षष्ठी से यतश्च निर्धारणं तुल्यार्थे अतुलो उपमाभ्यां पंचमी विभक्तेः। कालिदासः श्रेष्ठः अस्ति इत्युक्ते अत्र मुख्यतः पश्यामः चेत् अत्र किं भवति निर्धारणं भवति। कालिदासः अन्येषु श्रेष्ठः अस्ति इति अत्र बोधयति। अतः सूत्रम् अत्र सम्यक् विकल्प किं भवति यतश्च निर्धारणम् इति। कालिदासः श्रेष्ठः अस्ति इति रूपं कस्मिन् सूत्रेण निष्पद्यते इत्युक्ते यतश्च निर्धारणम् इति। निर्धारणक्षेत्रे षष्ठी भवति सप्तमी भवति। यथा यतश्च निर्धारणं क्षेत्रे कालिदासः श्रेष्ठः अस्ति इति आगच्छति, तदैव सप्तमी विभक्ति मध्ये अपि किं भवति कविषु कालिदासः श्रेष्ठः। अत्र निर्धारणे सप्तमी भवति, निर्धारणे षष्ठी भवति, सप्तमी अपि भवति एव। अतः यदि कश्चन सप्तमी अपि कुत्रचित् चिनोति चेत् तदपि शुद्धम् इत्येव परिभाति एव। अतः विकल्पद्वयमेव अत्र शुद्धं भवति, अतः एतत् स्मरणे स्थापनीयमेव। अस्तु परवर्ती प्रश्नं प्रति गच्छामः। 95 प्रश्नः एव भवति प्रश्नसङ्ख्या। प्रश्नस्य वदति पुनश्च चतुर्थी विभक्ति सम्पर्कीय प्रश्नः अस्ति। नमः स्वस्ति स्वहाश्च योगे का विभक्ति। नमः भवतु स्वस्ति भवतु स्वः भवतु एतेषां योगे का विभक्ति भवति। अत्यन्त सरलः प्रश्नः अस्ति, उत्तरमपि सम्यक् भवति चतुर्थी विभक्ति इति। नमः भवतु स्वस्ति स्वः एतेषां योगे भवति चतुर्थी विभक्ति इति। स्मरणे तत् स्थापनीयमेव। तथैव चतुर्थी विभक्ति विषये तु अहं पूर्वमेव उक्तवान्, किन्तु अत्र इतोपि किञ्चित् ध्यानं दातव्यम्। उपपद विभक्ति कारक विभक्ते वलीयसि इति एकं सूत्रं भवति। यत्र किं भवति नमः इति तु अस्ति एव, किन्तु तत्र नमः स्थाने यदि नमस्करोति इति भवति तत्र चतुर्थी विभक्ति न भवति। यथा गणेशाय नमः, अत्र नमः इति शब्दकारणात् चतुर्थी विभक्ति भवति, किन्तु यदि तत्र नमः इति स्थाने नमस्करोति इति आगच्छति चेत् तत्र चतुर्थी विभक्ति न भवति। नमः इति अस्ति, गणेशाय नमः इति भवति। स्वस्ति इति स्थाने प्रजानां स्वस्ति भवतु, प्रजाभ्यः स्वस्ति भवतु इति। स्वः इति स्थाने किं भवति अग्ने स्वः इति भवति। तथैव स्वधा इति अपि एकं पदमपि इतोपि एकं पदं भवति एव। अस्तु परवर्ती प्रश्नं गच्छामः। पंचम विभक्तेः सूत्रस्य उदाहरणम् अस्ति। पंचम विभक्तेः सूत्रस्य एकम् उदाहरणम् अत्र अस्ति। जननी जन्मभूमिश्च स्वर्गादपि गरीयसि रामेण विना ग्रामः पृथक्। विकल्पान् यदि एकवारं वयं पश्यामः, पंचमी विभक्तियुक्तं यदि अत्र किमपि पदम् अस्ति तर्हि तत् पदं भवति ग्रामात् पृथक् इति। पृथक् योगे तु पंचमी इति वयं जानीमः एव, स्वर्णात् पृथक् रामात् पृथक्। तथैव अत्र किं भवति ग्रामात् पृथक् इति भवति। अन्ये यथा रामेण विना तु अत्र तृतीय व्यक्ति अस्ति, ग्रामः पृथक् इति तु न भवति एव। जननी जन्मभूमिश्च स्वर्गादपि गरीयसि, स्वर्गात् अपि गरीयसि, एतदपि भवति, किन्तु सम्यक् इतोपि किं षष्ठतम आगच्छति ग्रामात् पृथक् इति आगच्छति एव। अस्तु एतद् ज्ञातवन्तः पंचम विभक्ति विषये। परवर्ती प्रश्नं प्रति गच्छामः। क्षणमेकं। परवर्ती प्रश्नः अस्ति कृतयोगे कर्मणि कर्तरि च का विभक्ति भवति। कृतयोगे का विभक्ति भवति। कृतयोगे यदि वयं पश्यामः सामान्यरूपेण पश्यन्तु कर्मणि कर्तरि निष्कासयतु कृतयोगे का विभक्ति चेत् षष्ठी विभक्ति। कृतयोगे कर्मणि षष्ठी भवति, कर्तरि अपि षष्ठी भवति। अतः सम्यक् विकल्पः अत्र षष्ठी विभक्ति एव आगच्छति। षष्ठी विभक्ति कारकस्य अन्तर्भुक्ता नास्ति एव, एतदपि अस्माकं स्मरणे स्थापनीयम्। अतः तत् सम्बन्धे षष्ठी इति उच्यते।
यतो अन्तिमे यत् अवशिष्ट ये खलु अवशिष्टाः सन्ति तान् एव पाणिनि षष्ठीविभक्ति मध्ये सम्पादयति, अतः तदुच्यते एव शेषे षष्ठी इति। परवर्ती प्रश्नं प्रति गच्छामः। पुनश्च संशोधन सन्दर्भे अस्ति एव अशुद्धम् अस्ति। एतेषु अशुद्धं किम् अस्ति? वृक्षस्य पर्णं, ग्रन्थस्य पाठः, सर्वे ज्ञातः, मम इष्टः। अत्र त्रयः विकल्पाः शुद्धम् अस्ति। केचते सर्वारम्भे पश्यन्तु वृक्षस्य पर्णम् इति शुद्धम् अस्ति, वृक्षस्य पत्राणि इति। ग्रन्थस्य पाठः एतदपि सम्यक् भवति। मम इष्टः इत्युक्ते मम इच्छा इति एतदपि स्पष्टताम् आगच्छति, किन्तु सर्वे ज्ञातः इति अशुद्धं भवति। ज्ञातः इति अत्र अशुद्धतां दर्शयति, यथा सर्वे ज्ञातारः इति एव शुद्धं भवति। अतः एतत् सम्यक् उत्तरम् अत्र किं भवति? तृतीयविकल्पः सर्वे ज्ञातः इति एव अत्र सम्यक् विकल्पः एव भवति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। दूरसमीपवाची शब्देषु विभक्ति भवति। दूर अथवा समीप इत्यादि शब्देषु का विभक्ति भवति? द्वितीया, पंचमी, सप्तमी, द्वितीया, तृतीया, सप्तमी, तृतीया, तृतीया, पंचमी अथवा द्वितीया, तृतीया, पंचमी, सप्तमी। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? चतुर्थं विकल्पः भवति। द्वितीय क्षेत्रे निकष इति आगच्छति। तद्वदेव पंचमी मध्ये अपि किं भवति? अस्माकम् आगच्छति पंचमी मध्ये आरात् अथवा अन्ति, तथैव आरात् इति एकं शब्दम् आगच्छति। सप्तमी मध्ये दूरे अन्तिके इति अपि शब्दम् आगच्छति। अतः वक्तुं शक्नुमः अत्र सम्यक् विकल्पः किं भवति? द्वितीया, तृतीया, पंचमी, सप्तमी। एते चत्वारः एव किं भवन्ति? अस्माकं दूर अथवा समीपवाचि शब्देषु विभक्तिषु आगच्छन्ति एव। दूर अथवा समीपवाचि शब्दाः कुत्र आगच्छन्ति इत्युक्ते द्वितीया, तृतीया, पंचमी, सप्तमी एतेषु क्षेत्रेषु एव एतेषाम् आगमनमेव सर्वदा भवति एव। तत्र मॉक टेस्ट मध्ये अहं तृतीयविकल्पं चितवान् आसम्, किन्तु बहवः तत्र प्रेषितवन्तः उदाहरणरूपेण सम्यक् विकल्पः किं भवति इति। तत्र सम्यक् विकल्पः भवति द्वितीया, तृतीया, पंचमी, सप्तमी इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। अन्तिमप्रश्नः अस्ति। अधोलिखितेषु अशुद्धं वाक्यम् अस्ति। ग्रामम् अजां नयति, वृक्षात् फलानि अवचिनोति, पुनश्च स शतं जयति देवदत्तं, तण्डुलान् ओटनं पचति। एतेषु अशुद्धं वाक्यम् अस्ति। ओटनम् इति अपि अशुद्धम् अस्ति। सम्यक् रूपेण यदि पश्यामः चेत् अत्र नाम सम्यक् विकल्पः भवति वृक्षात् फलानि अवचिनोति इति। अशुद्धं वाक्यम् अस्ति, वृक्षात् फलानि अवचिनोति इति। एतदपि भवति ओदनं स्थाने ओटनम् इति अभवत्, किन्तु टङ्कणगतदोषान् तु वयं न स्वीकुर्मः। सम्यक् विकल्पः अत्र भवति वृक्षात् फलानि अवचिनोति इति। सम्यक् विकल्पः